श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओं नमो भगवते रामकृष्णाय। सर्वेषां स्वागतम्। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे अद्य प्रभृति न्यायशास्त्रस्य पारिभाषिक शब्दानां समालोचनं भविता। व्याख्यानार्थम् उपस्थितः अस्ति डॉक्टर पुष्कर देव पूजारी। विद्वान् अयं कैलिकट आदर्श संस्कृत विद्यापीठम् इत्यतः आगतः अस्ति। महोदयः वेदान्तेषु न्यायादिशास्त्रेषु च कृतपरिश्रमः। सम्प्रति अद्वैतसिद्धिग्रन्थे अद्वैतसिद्धिरत्नाकरः इति एवं नामकः कश्चन पाठ्यक्रमः अथवा काचित् परीक्षा तदर्थं सिद्धतां कुर्वन्नस्ति। अचिरादेव तदपि समाप्यते तेन। प्रस्थानत्रयं प्रकरणग्रन्थाः वादग्रन्थाश्च महोदयेन सम्यक् अधीताः सन्ति, असकृत् पाठिताः अपि। एवं भूतः युवा विद्वान् शास्त्रसमर्पितबुद्धिः श्रीमद्विवेकानन्दस्वामिनां नाम्नि अर्पिते अस्मिन् विश्वविद्यालये अस्मच्छात्रान् समुद्दिश्य शास्त्राणि व्याख्याति इति अस्माकं सर्वेषां सन्तोषस्य अवसरः। पुष्करदेव पूजारी महोदयाय हार्दं स्वागतं व्याहरामः। व्याख्यानमालायाः आरम्भात् प्राक् अस्माकं विभागस्य अद्वैत वेदांत विद्वान् डॉक्टर शन्तनु अयाचित महोदयः किञ्चित् ब्रवीतु इति अनुरुन्धे। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। श्री गुरुभ्यो नमः। अस्यां सभायां विराजमानेभ्यः अस्माकं विभागाध्यक्ष स्वामिपादेभ्यः स्वामी जपसिद्धानन्दवर्येभ्यः प्रणामान् विनिवेद्य
अस्माकं सर्वेषामपि शास्त्रव्याख्यानेन आनन्दं जनयितुम् उपस्थितेभ्यः डॉक्टर पुष्कर देवपूजारी महोदयेभ्यश्च प्रणामान् विनिवेद्य यथा आदिष्टः अहं तथा किञ्चित् वक्तुं प्रयतिष्ये। तत्र अस्मासु उपस्थिताः ये पुष्कर देवपूजारी महोदयाः सन्ति तेषां कीर्तिध्वजः अत्यन्तं व्याप्तः वर्तते। विदुषाम् आह्वानं कृत्वा तेभ्यः अस्माकं छात्राणां सर्वेषामपि बोधः भवतु इति मनीषया प्रवृत्ताः अस्माकं स्वामिनः। अतः ईदृशानां विदुषां वयं मुखदर्शनं साक्षात् परिचयं प्राप्तुं शक्तवन्तः स्मः। अतः स्वामिपादेभ्यः ईदृश विद्वत्प्रियेभ्यः पुनः पुनः वयं नमस्कारपूर्वकं धन्यवादान् समर्पयामः। इमे ये विद्वांसः सन्ति ते वेदान्तरत्नपुरस्कारेण वेदान्तविद्वन्मणिपुरस्कारेण च गौरवं प्राप्तवन्तः सन्ति। एतेषां नैकशास्त्रेषु पाण्डित्यं वर्तते। अतः वयं युवविद्वांसमिमं प्राप्य अत्यन्तं मुदिताः स्मः। एवमेतेषाम् अल्पं परिचयं प्रदाय अहं किञ्चित् न्यायशास्त्रस्य वेदान्ताध्ययने आवश्यकता इति विषये किञ्चित् निमेषपञ्चकं वच्मि। तत्र काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति वचनम् अस्माभिः श्रुतमस्ति। काणादमित्यनेन न्यायशास्त्रस्य ग्रहणं भवति। तद् न्यायशास्त्रं परम्परायां पश्यामश्चेत् द्वेधा विभक्तं प्राचीनं नवीनमिति। तत्र प्राचीनन्यायशास्त्रगताः विषयाः एव नवीनया शैल्या उपस्थापिताः सन्ति। अतः शैलीभेदात् पुनः कणादप्रणीतशास्त्रस्य वैशेषिकदर्शनस्य गौतमीयन्यायदर्शनस्य च समानान् विषयान् स्वीकृत्य प्रवर्तते। अतः नव्यन्यायशास्त्रम् इति प्रसिद्धिः प्राप्ता अस्ति। तर्हि वेदान्तानाम् अध्ययने न्यायशास्त्रस्य उपयोगिता अस्ति वा न वा इति संशयः भवति। अस्य संशयस्य बीजं भवति शङ्करभगवत्पादादीनां काले नव्यन्यायस्य तु उत्पत्तिरेव नासीत्। तस्मात् संशयस्थानं भवति भाष्याध्ययने अस्य उपयोगिता अस्ति वा न वा इति। भाष्याध्ययनं विना ब्रह्मसाक्षात्कारमार्गः उद्घाटित एव न भवति खलु। यतोहि शास्त्रप्रमाणादेव ब्रह्म अस्माभिः अस्ति इति अवगतमस्ति, अन्यः मार्गः नास्ति। तर्हि शास्त्रस्य प्रामाण्यं कथम् अवगम्यते? भाष्यादि अध्ययनद्वारा। तद् अवगमे यदि उपकारकं वस्तु न्यायशास्त्रमस्ति तर्हि तद् वयं पठामः, नो चेत् अस्माकं प्रवृत्तिरेव न स्यात्। तर्हि तादृशं शास्त्रं दृष्ट्वा बहूनां भ्रमः भवति, भाष्योपकारकत्वं वा सिद्धान्तज्ञानोपकारकत्वं वा अस्य शास्त्रस्य नास्ति इति। किन्तु तत् परिहर्तुमेव बहुभिः विद्वद्भिः यत्नः कृतः। न्यायादिशास्त्राध्ययनं विना वेदान्ते यदि कश्चित् प्रविष्टः तर्हि सः अन्यायवेदान्ती इति कथ्यते। सः न्यायं न करोति वेदान्तेन सह इति। अतः श्रुतिरपि किं वदति? बिभेत्यल्पश्रुताद्वेदः इत्यादि वाक्यं प्रसिद्धमस्ति। अल्पश्रुताद्वेदः बिभेति। श्रुतिः वदति श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति। श्रोतव्यश्रुतिवाक्येभ्यः मन्तव्यश्चोपपत्तिभिः इत्यादि। अतः उपपत्तिद्वारा एव आत्मनः अनुसन्धानं कर्तुं शक्यमस्ति। तदेव बृहदारण्यकं पश्यामश्चेत् भाष्यकारैः उक्तमस्ति उपपत्तिप्रधानमेव इदं प्रकरणमस्ति इति। एतत् याज्ञवल्कीयं काण्डम् उपपत्तिप्रधानं। तर्हि उपपत्तियुक्तिः, सा युक्तिः कीदृशी अस्ति, कथं शास्त्रेण युक्तिः प्रदर्शिता इत्येतद् यदि सुचारुतया सरलतया अवगन्तव्यमस्ति
तर्हि नव्यन्यायगताः प्रमेयाः आधुनिककाले अवगन्तव्याः एव भविष्यन्ति। पुनः अद्वैतसिद्ध्यादयः ग्रन्थाः नव्यन्यायशैल्यामेव प्रणीताः। अतः नव्यन्यायशैल्यां ये ग्रन्थाः प्रणीताः ते तया एव शैल्या अवगन्तव्याः इति अस्ति मनसि, तर्हि तत् शास्त्रम् अध्येतव्यं। तद्विना तु इदं न सम्भवति। अतः नव्यन्यायशास्त्रविषये अस्माकं श्रद्धा दृढा भवतु, तत्र अस्माकं प्रवृत्तिरस्तु। तद्गतानां पदानां यथा यथं ज्ञाने जाते एव अग्रिमग्रन्थेषु यदा अन्वयः कर्तव्यः अस्ति तदा सः अन्वयः सुकरः भविष्यति। अन्यथा कदाचित् वाक्यं पठ्यते अस्माभिः अत्यन्तं दीर्घं वाक्यं, यत्र मया एकः ग्रन्थः ह्यः श्रुतः अस्ति, ग्रन्थस्य नाम श्रुतं, तत्र किमुक्तमिति च श्रुतं। तत्र किमुक्तं नाम सत्प्रतिपक्षविजयः इति क्रोडपत्रात्मकः ग्रन्थः कश्चित् प्रकाशितः भविष्यति। पुनः तस्य ग्रन्थस्य विषये कश्चित् विद्वान् ह्यः एव श्रावितवान्। एकं पत्रं पूर्णं मया दृष्टं, समग्रपत्रे अवच्छेदकावच्छिन्न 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 इत्येव प्रयोगः। तर्हि किम् अवच्छेदकं किम् अवच्छिन्नम् इत्येवं संशयः भवति। तादृशस्य संशयस्य निराकरणं कदा भवेत्, कथं भवेत् इति चेत् अस्माकं पूर्वं तद्विषयकं ज्ञानम् आवश्यकमस्ति, पारिभाषिकशब्दानां ज्ञानम् आवश्यकमस्ति। तद्विना पारिभाषिकशब्दज्ञानं विना कथं महावाक्यानां विचारः भवति। पुनः वेदान्ते यानि महावाक्यानि इति कथ्यन्ते तद् महावाक्यं पारिभाषिकं पदमस्ति। पुनः मीमांसायां यद् महावाक्यमित्युच्यते तद् अनेकानां वाक्यानां समूहात्मकमस्ति। एवं सर्वविधं पारिभाषिकं पदम् अस्माकं ज्ञातं भवति, तर्हि एव अस्माभिः वाक्यार्थनिर्णयः कर्तुं शक्यः अस्ति। एवं ईदृशं सर्वं शास्त्रस्य अत्यन्तं गभीरं तत्त्वं स्वामिनः ज्ञातवन्तः। अस्माकं छात्राणामपि तत् ज्ञानं भवतु इत्यतः तैः महन्तः विद्वांसः डॉक्टर पुष्कर देवपूजारी महोदयाः आहूताः सन्ति। ते च अत्र अस्मान् न्यायशास्त्रगतानां पारिभाषिकशब्दानां कथं प्रयोजनं भवति, कथं तेषां व्यवहारः भवति इत्यादि विषयकं ज्ञानं प्रयच्छन्ति। अतः तेषामत्र स्वामिनां पक्षतः, अस्माकं सर्वेषां प्रियाणां छात्राणां पक्षतः, मत्पक्षतश्च विभागपक्षतश्च अहं स्वागतं करोमि, तेषां च प्रणामं विनिवेदयामि। नमस्कारः। धन्यवादाः शन्तनवे। अल्पेन कालेन अल्पैः शब्दैश्च अध्ययनस्य प्रासङ्गिकताम्, अध्ययनस्य उपयोगित्वं च प्रतिपादितवान् अस्ति। वेदान्ते तथा अत्र वैयाकरणाः अपि सन्ति। अस्मद्विभागे विषयद्वयं स्नातकोत्तरस्तरे पठ्यते। एकः भवति अद्वैतवेदान्तः, अन्यच्च पाणिनीयं व्याकरणं। वेदान्ते यथा तथा व्याकरणेपि सर्वे जानन्ति, यः शेखरादिग्रन्थं प्रविष्टवान् अस्ति, न्यायशास्त्रं विदा प्रतिपदं विघ्नाः एव भवेयुः। तथा योगशास्त्रे च समाधि वृत्ति, योगशास्त्रे पञ्चवृत्तयः याः प्रतिपादिताः, तत्र पुनः संशयः भवति, अनेनैव गतार्थः खलु पुनः अन्या वृत्तिः कुतः उच्यते। न्यायशास्त्रबलेनैव तस्य प्रतिपादनं शक्यं। सर्वत्र शास्त्रेषु इदम् उपयोगि, अतः तस्य विषये वक्तव्यं नास्ति। अविलम्बेन सम्प्रति विषयं प्रविशामः। डॉक्टर पुष्करदेवी पूजारी महोदयः विषयम् आरभताम् इति अनुरुन्ध्महे। जय राम कृष्ण। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म, तस्मै श्री गुरवे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां, लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अत्र प्राधान्येन
शास्त्रि द्वितीयवर्षीयाः छात्राः सन्ति वा? नाम आचार्यछात्राः अपि सन्ति? सर्वे सन्ति। तर्हि आचार्यछात्राणां कदाचित् मया उच्यमानाः विषयाः अत्यन्तमेव सरलाः इति आचार्यछात्राणां चिन्तनं तथा स्यात्। अहं चिन्तितवान् आसं यत् शास्त्रिप्रथमवर्षीयाः द्वितीयवर्षीयाश्च छात्राः भवन्ति, तदनुसारेण केचन विचाराः निरूपणीयाः इति मया चिन्तितं स्यात्, मया चिन्तितम् आसीत्। पश्यामः, अन्येषामपि कश्चित् उपयोगः भवति चेत् सम्यक् एव, अन्यथा पुनः पठनं रिविजन् भविष्यति। किमपि पुस्तकं मया न आनीतम् अस्ति यत् भगवत्या स्मार्यते तत् अहं वदामि। अत्र शैत्यमपि बहु वर्तते, मध्ये मध्ये पानीयं स्वीकृत्य अहं केरलदेशेभ्यः आगतः। तत्र तु फ़्यान् विना कार्यं न चलति, तथा घर्मः अस्ति। अत्र आगत्य बहु शैत्यमस्ति, अतः मध्ये मध्ये पानीयं स्वीक्रियते, अन्यथा न चिन्तयन्तु, इदम् अनादरार्थं नास्ति। भवन्तः मध्ये मध्ये पानीयं स्वीकर्तुम् इच्छन्ति चेदपि अवकाशः अस्ति। तत्र पुनः उत्थाय प्रष्टव्यम् अहं जलं पिबामि वा इत्यस्य अपेक्षा नास्ति। एतावत्पर्यन्तं स्वामिपादैः मन्मित्रेण च शन्तनुमहाभागेन तर्कशास्त्रस्य उपादेयत्वम् इति विषयम् अधिकृत्य संक्षेपेण किञ्चित् निरूपितम्। ततोप्यतिरिच्य अंशद्वयम् अहं वदामि, अनन्तरं कञ्चित् विषयं प्रविशामः। यदा न्यायशास्त्रस्य उपादेयत्वं निरूपणीयं तदानीम् एकः अत्यन्तं प्रसिद्धः श्लोकः सर्वैः स्मर्तव्यः वर्तते। एकं चम्पूकाव्यं वर्तते, विश्वगुणादर्शचम्पूः इति तस्य नाम। द्वयोः यक्षयोः संवादः तस्मिन् काव्ये उल्लिखितः वर्तते। एकः यक्षः सर्वत्र आक्षेपं करोति, अपरश्च यक्षः सर्वत्र समाधानं ददाति। आङ्ग्लभाषायां तयोः कृते एकं समीचीनं पदम् अस्ति। एकः पेस्टिमिस्ट् वर्तते, एकः ऑप्टिमिस्ट् वर्तते। एकः सर्वत्र नेगेटिव् एव पश्यति, एकः सर्वत्र पॉजिटिव् एव पश्यति। समग्रं काव्यं तदाधारीकृत्यैव वर्तते। विमाने डयमानौ द्वौ पृथिव्याः यात्रां कुर्वाणौ स्तः। कदाचित् काशीं गच्छन्ति, एकः काश्याः निन्दां करोति, अपरः समाधानं करोति। एवं रूपेण बहुवर्णनमस्ति। तत्प्रसङ्गे कुत्रचित् एकः यक्षः तर्कशास्त्रस्य निन्दां करोति। एते सर्वेपि कर्कशतार्किकाः घटपटादीन् पदान् उपयुञ्जानः भवन्ति, आत्मतत्त्वं नैव परिगणयन्ति। घटः घटः अवच्छिन्नम् अवच्छेदकम् एतावदेव ते वदन्ति। मोक्षमार्गे तर्कशास्त्रस्य कोऽप्युपयोगो नास्ति इति। पश्यन्तु, इदम् एकं गृहपाठरूपेणापि वर्तते, होम्वर्क् इति। पूर्वपक्षसङ्ग्राहकश्लोकाः केचन सन्ति, तर्कशास्त्रस्य निन्दापराः श्लोकाः। ते सङ्ग्राह्याः भवद्भिः श्वः वक्तव्याश्च। अहं तु अपरः यक्षः यत् समाधानमुक्तवान् तत्रत्यम् एकं श्लोकं स्मारयामि।
न्यायशास्त्रस्य उपयोगो नास्ति इति वक्तुं केचन श्लोकाः सन्ति। पृष्टस्य सर्वस्यापि प्रश्नस्य कृतस्य सर्वस्याप्याक्षेपस्य समाधानार्थमपि केचन श्लोकाः सन्ति। तेषु एकं प्रसिद्धं श्लोकम् अहं श्रावयामि, यत्र न्यायशास्त्रस्य उपादेयत्वम् अस्ति न वा इति अत्यन्तं स्फुटं प्रतीयते। मोहं रुणद्धि विमलीकुरुते च बुद्धिम् इति श्लोकः आरभ्यते। मोहं रुणद्धि विमलीकुरुते च बुद्धिं सूते च संस्कृतपदव्यवहारशक्तिं शास्त्रान्तराभ्यसनयोग्यतया युनक्ति तर्कश्रमो न कुरुते किमिहोपकारम् इति श्लोकः अस्ति। प्रथमं वाक्यं लिखित्वा स्थापयन्तु, अनन्तरं गूगल् मध्ये अन्वेषणं शक्यते। मोहं रुणद्धि विमलीकुरुते च बुद्धिम् इदं लिखन्तु, अवशिष्टस्य अर्थतः अनुवादम् अहं करोमि। मोहं रुणद्धि भ्रान्तिम् अपाकरोति इत्याशयः। विमलीकुरुते च बुद्धिं चित्तस्य शुद्धिं सम्पादयति, चित्तस्य मालिन्यं वारयति, चित्तं विमलीकरोति, बुद्धिं तीक्ष्णां करोति। बुद्धेः अतैक्ष्ण्यम् एव मालिन्यं, तत् मालिन्यं वारितं चेत् बुद्धेः तीक्ष्णता सम्पद्यते। मोहं रुणद्धि विमलीकुरुते च बुद्धिं सूते च संस्कृतपदव्यवहारशक्तिं। सूते प्रसूते जनयति। किं जनयति? संस्कृतव्यवहारः सम्यक् कथं कर्तव्यः इति तर्कशास्त्राध्ययनेन अवगन्तुं शक्यते। इदं कस्यचित् प्रश्नस्य उत्तरं। तेन कश्चित् आक्षेपः कृतः अस्ति, एते संस्कृतमेव न जानन्ति, कानिचित् पदानि एव जानन्ति, घटपटादिकं वदन्तः कालं यापयन्ति इत्यस्य आक्षेपस्य इदं समाधानं तर्कश्रमः इति कर्तृपदं। तर्कश्रमः मोहं रुणद्धि, तर्कश्रमः विमलीकुरुते बुद्धिं, तर्कश्रमः पुनः किं करोति? सूते प्रसूते जनयति। किं जनयति? संस्कृतपदव्यवहारशक्तिं। पुनः किं करोति? शास्त्रान्तर अभ्यसनयोग्यतया युनक्ति। शास्त्रान्तरस्य अभ्यासे योग्यतां सम्पादयति। तर्हि इतोपि कीदृशः उपकारः कर्तव्यः? अयमेव बहु उपकारः वर्तते इति आशयेन कश्चित् श्लोको वर्तते। अयं श्लोकः अवश्यं सर्वैः सङ्ग्राह्यः। अन्येपि केचन श्लोकाः तर्कशास्त्रस्य माहात्म्यं बोधयितुं विश्वगुणादर्शचम्पूकाव्ये वर्तन्ते। कृपया तान् अन्विष्य स्थापयन्तु। किञ्च वेदान्तशास्त्रं ये पठन्ति तेषां कृते विशेषेण एकः सन्दर्भः मया वक्तव्यः। श्रीमच्छङ्करभगवत्पादैरेव तैत्तरीय उपनिषद्भाष्यादौ तैः वेदान्तार्थः कथं गृहीतः इति निरूपितम्। तैः स्वकपोलकल्पितः अर्थः भाष्यरूपेण लिखितः इति नास्ति। सम्प्रदायानुसारेण गुरुपरम्पराम् अनुसृत्य तैः वेदान्तार्थः कथं ज्ञातः इति ते स्वयमेव मङ्गलश्लोके निरूपयन्ति। यैरिमे गुरुभिः पूर्वं पदवाक्यप्रमाणतः व्याख्याताः सर्ववेदान्ताः इति तत्र वचनम् अस्ति। गुरुभिः वेदान्ताः व्याख्याताः। कथं व्याख्याताः? पदवाक्यप्रमाणतः व्याख्याताः। पदशास्त्रं व्याकरणशास्त्रं, वाक्यशास्त्रं पूर्वमीमांसाशास्त्रं, प्रमाणशास्त्रं न्यायशास्त्रं। तथा च गुरवः वेदान्तव्याख्यानावसरे त्रीणि अपि शास्त्राणि उपजीव्य व्याख्यानं कृतवन्तः। ततः मयापि वेदान्तो ज्ञातः वर्तते इति प्रतिज्ञा अस्ति तेषाम्। एवमेव ईक्षत्यधिकरणभाष्येपि एकं वचनमस्ति। पदवाक्यप्रमाणज्ञेन आचार्येण पूर्वपक्षः निराकर्तव्यः इति आशयेन किञ्चित् वाक्यं वर्तते। अतः भाष्याध्ययनम् अपि शास्त्रत्रयम् उपजीव्य इव कर्तव्यम् इति साम्प्रदायिकानाम् आग्रहो वर्तते। अवगम्यमानमस्ति खलु?
मध्ये कोऽपि प्रश्नः अस्ति चेत् अवश्यं प्रष्टुं शक्यते। इतोपि सरला भाषा भवतु इति अस्ति वा? इदम् अवगन्तुं शक्यते खलु स्पष्टतया? तत्र सिद्धान्तबिन्दुः इति कश्चित् ग्रन्थः वर्तते, मधुसूदनसरस्वती स्वामिपादैः विरचितः। तस्य मङ्गलश्लोकः इत्थं वर्तते। मङ्गलश्लोकस्य कश्चित् अंशः यः अस्माकम् अपेक्षितः सः अधुना उच्यते मया किमर्थं नूतनः ग्रन्थः रच्यते इति ते कारणं वदन्ति। ग्रन्थादौ प्रतिज्ञा क्रियते मया ग्रन्थः रच्यते, किमर्थं रच्यते इति प्रश्नः। तत्र ते उत्तरं वदन्ति, वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। अहं कमपि प्रबन्धं कुर्वे, अहं किञ्चित् प्रकरणं करोमि। किमर्थं करोमि? केषां कृते करोमि? केषाम् उपयोगाय करोमि? एतद् ग्रन्थ अध्ययनेन केषां प्रयोजनं स्यात्? वेदान्तशास्त्रश्रवणालसानां, वेदान्तशास्त्रं श्रोतुं येषाम् आलस्यं वर्तते अथवा योग्यता नास्ति तेषां कृते कञ्चित् प्रबन्धम् अहं करोमि इति वर्तते मङ्गलश्लोके। तस्य व्याख्याने वेदान्तशास्त्रं नाम किम् इति ब्रह्मानन्दस्वामिपादैः प्रतिपादितम्। वेदान्तशास्त्रं श्रोतुं येषाम् आलस्यं वर्तते तेषां कृते अहम् इमं ग्रन्थं करोमि इति प्रतिज्ञा। वेदान्तशास्त्रं नाम किम् इति चिन्तनीयं किल? वेदान्तो नाम उपनिषत्, स्पष्टं। वेदान्तशास्त्रं नाम किम्? वेदान्तशास्त्रम् इत्यस्य व्याख्यानं कृतं भगवद्बादरायणप्रणीतब्रह्मसूत्र तद्भाष्य तदीयटीका वाचस्पत्य इत्युक्ते भामती, तदीयटीका कल्पतरुः, तदीयटीका परिमळः इति परिमळान्तं वेदान्तशास्त्रम् इति तत्र व्याख्यानं वर्तते। पञ्चग्रन्थाः वेदान्तशास्त्रमित्युक्ते भगवता बादरायणेन प्रणीतं ब्रह्मसूत्रं, शङ्करभगवत्पादैः प्रणीतं भाष्यं, वाचस्पतिमिश्रैः प्रणीता भामती, अमलानन्दस्वामिपादैः भामत्याः व्याख्यानं कृतं भामती कल्पतरुः, कल्पतरोर्व्याख्यानं श्रीमद्भिः अप्पय्यदीक्षितेन्द्रैः कृतं परिमळः, कल्पतरुपरिमळः इति पञ्चग्रन्थाः मिलित्वा वेदान्तशास्त्रम् इति। कदाचित् एकवारं भामतीं वा कल्पतरुं वा परिमलं वा पश्यन्तु, न्यायशास्त्रं विना तत्र गतिरेव नास्ति। तर्हि वेदान्तशास्त्रं श्रोतव्यं चेत् अवश्यं न्यायशास्त्रस्य उपादेयता वर्तते। अन्यथापि इदानीं प्रारम्भिकाः ये प्रकरणग्रन्थाः सन्ति परिभाषादयः, यद्यपि सर्वैश्चिन्त्यते परिभाषा अत्यन्तं क्लिष्टा। परिभाषा इत्युक्ते वेदान्तपरिभाषा। वैयाकरणानाम् अन्या परिभाषा अस्ति। वेदान्तिनां परिभाषा इत्युक्ते धर्मराजाध्वरीन्द्रप्रणीता वेदान्तपरिभाषा। सः ग्रन्थः क्लिष्टः इति सर्वैः उच्यते, किन्तु सः प्रकरणग्रन्थः एव, इत्युक्ते प्रारम्भे पठनीयः ग्रन्थः एव। तत्रापि न्यायशास्त्रम् एव बहुलं वर्तते। अतः तर्कश्रमः अवश्यं सर्वैः कर्तव्यः। स्वामिचरणैः यथा उक्तं परिभाषेन्दुशेखरादौ पङ्क्तिसमन्वयः कर्तव्यः चेत् न्यायशास्त्रं विना गतिरेव नास्ति। एतन्मनसि निधाय केषाञ्चित् पदानां सरलया रीत्या बोधः कर्तुं शक्यते न वा इति एकः प्रयासः मया विधीयते। यथा मया पूर्वमुक्तं, यदि अत्र आचार्यच्छात्राः अपि स्युः तर्हि कदाचित् तेषां बोर् भवेत्। बोर् इत्यस्य संस्कृतं पदं किमपि अस्ति वा? जामिता भवेत् इति वा? तत्तु एकं पारिभाषिकं पदमस्ति वस्तु। मीमांसायां तत्पदम् आगतं जामि वा एतद् यज्ञस्य क्रियते इत्यादि स्थलेषु। जामितापि भवेत्, कदाचित् निद्रापि भवेत्। कदाचित् प्रातः प्रातः शैत्यमस्ति, निद्रायाः सम्भावना अपि अस्ति, अदृष्टम् अपि सः करोति चेत् निद्रा अवश्यं भविष्यति। किन्तु प्रयत्नेन मनः अत्रैव स्थापयित्वा
यदि उपविशन्ति तर्हि कश्चिद्वा नूतनः अंशः अवगन्तुं शक्येत इति अहं मन्ये। अस्तु वा? तर्हि पश्यन्तु, पुस्तकं नास्ति, केनचित् क्रमेण मया विचारः प्रस्तूयते। यदि मध्ये प्रश्नः वर्तते तर्हि अवश्यं पृच्छन्तु। अयमेव विचारः किमर्थम् आरब्धः इति प्रश्नं न कुर्वन्तु। सङ्गत्यादिकं नास्ति, कश्चित् विचारः उच्यते, तेन कश्चित् लाभः भवितुम् अर्हति इति मे मतिः। अस्तु वा? अनुमितेः लक्षणं ज्ञायते वा? इदानीं वयं यदा भाषणं कुर्मः तदानीं तर्कशास्त्रम् अनुसृत्य भाषणम् इत्युक्ते अनुमितेर्लक्षणं ज्ञायते वा इत्यस्य तर्हि तत्र वेदान्तपरिभाषायां यत् लक्षणम् उक्तं तन्न वदन्तु। तर्कसङ्ग्रहः दृष्टः खलु? तर्हि तर्कशास्त्रं मनसि निधाय विचारं कुर्मः। अनुमितेः लक्षणं जानन्ति वा? परामर्शजन्यं ज्ञानम् अनुमितिः। पृथिव्याः लक्षणं जानन्ति वा? गन्धवती पृथिवी। वायोर्लक्षणं जानन्ति वा? स्पर्शवान् वायुः। तर्हि मम इदानीम् एकः अवकाशः लब्धः। फस्ट् पायिण्ट्, भवन्तः यद् उत्तरम् उक्तवन्तः तद् उत्तरं समीचीनं नास्ति। पृथिव्याः लक्षणं किम् इति प्रश्नः अस्ति, पृथिवी का इति प्रश्नो नास्ति। भेदम् अवगच्छन्तु। पृथिवी का इति प्रश्नस्य अन्यत् उत्तरं, पृथिव्याः लक्षणं किम् इति प्रश्नस्य अन्यदुत्तरं। सम्यक् वा? यद्यपि भवतां मनसि उत्तरं सम्यक् एव स्फुरति, तथापि कथनावसरे यदि दोषः क्रियते तर्हि व्युत्पत्तिर्नास्ति इति श्रोता चिन्तयेत्। इत्युक्ते परीक्षावसरे यदि मौखिकपरीक्षावसरे यदि कश्चित् परीक्षकः एवं पृष्टवान् पृथिव्याः लक्षणं किम् इति, भवन्तः उत्तरम् उक्तवन्तः गन्धवती पृथिवी, तर्हि परीक्षकः किं चिन्तयेदित्युक्ते यद्यपि सः विषयं जानाति किन्तु सूक्ष्मेक्षिकतया यत् वक्तव्यं तत् न वदति, अन्यदेव किमपि वदति। कः दोषः इति अवगतं वा? दोषः कः इत्युक्ते लक्षणं खलु पृष्टं। लक्षणं नाम पृथिव्यां विद्यमानः असाधारणो धर्मः वक्तव्यः। लक्षणं पृष्टं चेत् असाधारणो धर्मः वक्तव्यः। किं न वक्तव्यं? धर्मी न वक्तव्यः। पृथिवी का इति धर्मिविषयकः प्रश्नः, पृथिव्याः लक्षणं किम् इति धर्मविषयकः प्रश्नः। सम्यक्? तर्हि इमम् अंशं स्मर्तुं शक्नुवन्ति। इतः परं यदा यदा कोऽपि लक्षणं पृच्छति तदानीं लक्ष्ये विद्यमानः असाधारणो धर्मः उच्यताम्। अस्तु वा? तर्हि पृथिव्याः लक्षणं गन्धवत्वं पृथिव्याः लक्षणम् इत्युक्ते गन्धवत्वं पृथिव्याम् अस्ति इति खलु? गन्धवत्वम् इति कश्चित् धर्मः पृथिव्यां वर्तते, सः पृथिव्याः एव असाधारणो धर्मः। असाधारणो धर्मः इत्यस्य अर्थः ज्ञायते वा? असाधारणो धर्मः दोषत्रयरहितः इति ग्रन्थेषु अस्ति। सामान्यतया वक्तव्यं चेत् लक्ष्यमात्रवृत्तिः धर्मः। लक्ष्ये सर्वत्र वर्तेत, अलक्ष्ये नैव वर्तेत, तादृशः धर्मः असाधारणो धर्मः। सम्यक्? तर्हि पृथिव्याः असाधारणो धर्मः कः? गन्धवत्वं। तर्हि गन्धवत्वं पृथिव्याम् अस्ति इति खलु? गन्धवत्वं पृथिव्याम् अस्ति, सर्वे अङ्गीकुर्वन्ति वा? गन्धवत्वं पृथिव्याम् अस्ति। अयं घटः इति चिन्तयन्तु, इदं भूतलम् इति चिन्तयन्तु। घटः भूतले अस्ति, अर्थः अवगम्यते? घटः भूतले वर्तते। केन सम्बन्धेन वर्तते? घटः भूतले संयोगसम्बन्धेन वर्तते। तद्वत् गन्धवत्वं पृथिव्यां केन सम्बन्धेन वर्तते? गन्धवत्वं पृथिव्यां समवायसम्बन्धेन वर्तते।
गन्धः पृथिव्यां गन्धः वर्तते वा? गन्धवत्वमपि वर्तते, गन्धोऽपि वर्तते, द्वयमपि वर्तते वा? सम्यक् चिन्तयन्तु। पृथिव्यां गन्धः वर्तते वा? पृथिव्यां गन्धवत्वं वर्तते वा? हाँ, तर्हि भवान् कस्यां कक्षायां पठति? पश्यन्तु, गन्धवत्वं पृथिव्यां वर्तते वा, गन्धः पृथिव्यां वर्तते वा इति प्रश्नः कृतः खलु। अस्य प्रश्नस्य द्वयमपि पृथिव्यां वर्तते इति उत्तरं नास्ति। कुतः इत्युक्ते गन्धवत्वम् ఈజ్ ఈక్వల్ టు गन्धः। गन्धवत्वम् इति कश्चित् अन्यः धर्मः, गन्धः इति अन्यः धर्मः इति नास्ति। तथा नास्ति। गन्धवत्वं गन्धः एव, घटवत्वं घटः एव। घटवत् भूतलं, भूतले घटवत्वं वर्तते इत्युक्ते किं वर्तते? घटः एव खलु वर्तते। अन्यत् किञ्चित् घटवत्वं वर्तते वा? न वर्तते खलु। तर्हि सामान्यतया अनेन यथा उक्तं तथा स्मरन्तु, तद्वत्वं तदेव इति श्रुतमस्ति वा? इदं तु सामान्यतया नैयायिकाः वदन्ति तद्वत्वं तदेव इति। वैयाकरणैः इतोपि समीचीनः नियमः अस्मिन् स्थले वक्तुं शक्यते। शक्यते वा? वैयाकरणाः सन्ति वा अत्र? तद्वत्वं तदेव इति यदुक्तं तत्तु अत्यन्तं बालानां बोधाय उपकाराय अस्माभिः उच्यते। किन्तु तद्वत्वं तदेव कुतः इत्यस्य उत्तरं वैयाकरणानां निकटे वर्तते। वर्तते वा? अस्माकं तत्सत्यं, गन्धत्वविशिष्टः एव भवति गन्धः। किन्तु इदानीं गन्धत्वस्य विषये चर्चा नास्ति। गन्धवत्वं गन्धः एव इति शब्दमर्यादया वक्तुं शक्यते वा इति। इत्युक्ते व्याकरणनियमानुसारेण। अस्तु, इदं दृष्ट्वा आगच्छन्तु। गृहकार्यमेकं लिखन्तु। तत्र कः वैयाकरणानां कः नियमः वर्तते? तद्वत्वं तदेव इति सत्यं। कुतः? कश्चिन् नियमः वर्तते। इदं गृहकार्यमिति अहं किमर्थं वदामि इति जानन्ति वा? यतोहि शब्दशः नियमम् अहमपि न स्मरन्नस्मि खलु। अतः तत्र वैयाकरणाः प्रष्टव्याः अस्माभिः। कश्चित् नियमः वर्तते अवश्यं, यतोहि शब्दमर्यादया सः अर्थः लभ्यते। गन्धवान् इत्यत्र कः प्रत्ययः? गन्धः अस्य अस्ति इति गन्धवान् मतु प्रत्ययः खलु। गन्धवत्वम् इत्यत्र अन्ते कः प्रत्ययः? त्व प्रत्ययः, इत्युक्ते भावप्रत्ययः। सत्यं खलु। तस्य भावस्त्वतलौ इति सूत्रं। सम्यक्। तर्हि मधुबन्तात् यदि भावप्रत्ययः क्रियते तर्हि कः अर्थः सिद्ध्यति इति व्याकरणे कश्चित् नियमः अस्ति। अवगतं वा? अहं हिण्ट् दत्तवान्। हिण्ट् अस्ति, मतु प्रत्ययान्तं पदमस्ति, गन्धवान् इति पदं। तदनन्तरं भावप्रत्ययः मया क्रियते, गन्धवत्वम् इति पदं सिद्ध्यति। तर्हि अस्माभिः कः नियमः अन्वेष्टव्यः अस्ति? मधुबन्तात् कृतः भावप्रत्ययः कीदृशम् अर्थं बोधयति? प्रायः प्रकृत्यर्थं बोधयति इति स्यात्। इदानीं नियमः एव आगतः। तर्हि मधुबन्तात् कृतः भावप्रत्ययः प्रकृत्यर्थं बोधयति, तर्हि गन्धवत्वं गन्धः एव। अवगतं वा? सम्यक् अवगतं न वा? गन्धः इति एकं पदम् अस्ति। सम्यक्। तत्र प्रकृत्यर्थः गन्धः। सम्यक्। अनन्तरं तस्मात् पदात् मतु प्रत्ययः कृतः। गन्धः अस्य अस्मिन् अस्ति इति गन्धवान्, स्त्रीलिङ्गे अस्ति इति कृत्वा गन्धवती। सम्यक्। तर्हि मधुबन्तं पदमिदं गन्धवत् इति प्रातिपदिकं स्यात्। मधुबन्तं पदं। ततः अस्माभिः भावप्रत्ययः कृतः। तर्हि मधुपन्तात् कृतः भावप्रत्ययः प्रकृत्यर्थं बोधयति, तर्हि गन्धवत्वं गन्धः एव इति सिद्ध्यति। तद्वत्वं तदेव इति नियमस्य
कः आशयः इति अवगतं वा? तर्हि इदं स्मरन्तु। इदानीम् अंशद्वयं जातं। यदा लक्षणं पृच्छते तदानीम् असाधारणो धर्मः वक्तव्यः। सम्यक्। किञ्च पर्वतो वह्निमान् इत्यपि अस्ति खलु? तर्हि पर्वते वह्निमत्वम् अस्ति वा पर्वते वह्निरस्ति वा इत्युक्ते द्वयमपि अस्ति इति न वदन्तु। वह्निमत्वं वह्निरेव। सम्यक्। संयोगित्वं संयोगः एव। केवलं प्रत्ययः भिद्यते। संयोगवत्वम् इति वक्तव्ये संयोगित्वम् इति उक्तं। पश्यन्तु, संयोगः अस्य अस्ति इति संयोगवान् इत्यपि वक्तुं शक्यते, संयोगी इत्यपि वक्तुं शक्यते। अवगम्यते वा? संयोगित्वं संयोगः एव, वह्निमत्वं वह्निरेव, गन्धवत्वं गन्धः एव। इदम् अहम् आदौ किमर्थं वदामि इत्युक्ते अग्रे मया यन्निरूपणीयमस्ति तत्र स्खलनं मास्तु इति कृत्वा। प्रसङ्गात् किञ्चित् स्मर्यते तदुच्यते। मम प्रधानः प्रश्नः कः इत्युक्ते अनुमितेर्लक्षणं किम् इति जानन्ति वा? लक्षणं वदन्तु। परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। सम्यक्। परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। अत्र दलकृत्यम् इति पदं तु श्रुतं स्यात्। तदर्थं काचित् शैली वर्तते इत्यपि ज्ञायते। विशेष्य दल अनुपादाने, विशेष्य दल अनुपादाने, विशेषण दल अनुपादाने इत्यादि प्रयोगाः भवन्ति इति जानन्ति वा? जानन्ति खलु? तर्हि वायोः लक्षणम् एकवारं वदन्तु। रूपरहितत्वे सति स्पर्शवत्वं वायोर्लक्षणम्। सम्यक्। रूपरहितत्वमात्रोक्तौ कः दोषः भवति? आकाशादौ अतिव्याप्तिर्भवति। तद्वारणाय स्पर्शवत्वदलम्। तावन्मात्रोक्तौ पृथिव्यादौ अतिव्याप्तिर्भवति। तद्वारणार्थं रूपरहितत्वं। सम्यक्। सति इति पदस्य कः अर्थः? रूपरहितत्वे सति इत्युक्ते विशिष्ट रूपरहितत्व विशिष्ट स्पर्शवत्वं वायोर्लक्षणं। सम्यक्। एवमेव अनुमितेर्लक्षणे अपि दलद्वयं वर्तते। परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। सम्यक् अस्ति वा? परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। सम्यक् अस्ति? दलकृत्यं वक्तुं शक्यते वा? ज्ञानत्वमात्रोक्तौ इत्युक्ते ज्ञानत्वम् अनुमितेर्लक्षणम् इत्युक्ते कोऽपि दोषः अस्ति वा? प्रत्यक्षादौ अतिव्याप्तिर्भवेत्। प्रत्यक्षादौ इति आदिपदेन किम् इति स्मरन्ति वा? उपमितिः शाब्दबोधः। सम्यक्। प्रत्यक्षे अपि ज्ञानत्वं वर्तते, उपमितौ अपि ज्ञानत्वं वर्तते, शाब्दबोधे अपि ज्ञानत्वं वर्तते। तर्हि ज्ञानत्वम् अनुमितेर्लक्षणम् इति उच्यते चेत् प्रत्यक्षादौ अतिव्याप्तिः स्यात्। सम्यक्। तद्वारणाय परामर्शजन्यत्वम् इति विशेषणदलं योजनीयम्। सम्यक्। तर्हि परामर्शजन्यत्वम् अनुमितेर्लक्षणं भवतु। परामर्शध्वंसे अतिव्याप्तिर्भवति। परामर्शजन्यत्वम् अनुमितेर्लक्षणं चेत् परामर्शध्वंसे अतिव्याप्तिर्भवति। सम्यक् वा? परामर्शध्वंसे परामर्शजन्यत्वम् अस्ति वा? घटध्वंसे घटजन्यत्वम् अस्ति वा? घटः घटध्वंसस्य जनको वा? घटः घटध्वंसस्य जनको वा? यः मुद्गरपातेन घटं नाशयति सः खलु ध्वंसस्य जनकः। घटः यदि न स्यात् तर्हि ध्वंसः न स्यात् इति वा?
भोः अयं कीदृशः आक्षेपः इत्युक्ते तर्हि तथा सति गर्दभः अपि घटस्य जनकः स्यात्। गर्दभो यदि न स्यात् तर्हि नदीतीरतः सिकताः केन आनेतव्याः? अथवा कुलालपिता यदि न स्यात् तर्हि कुलाल एव न स्यात्। कुलालः नास्ति चेत् घटः कथं? तर्हि घटं प्रति कुलालपिता अपि कारणम्। अस्तु, घटं प्रति किं कारणम् इति एकवारम् उच्यताम्। कारणसमूहः अपेक्षितः। घटं प्रति किं किं कारणं? घटस्य सामग्री का इति ज्ञायते वा? हा, दण्डः, चक्रं, तन्न अवगतं मया। तृतीयं पदम् इत्युक्ते न श्रुतम्। दण्ड इत्यस्य अपरं पदं। तर्हि न न न न न न नाम एवं वक्तुं शक्यते वा? घटः घटरूपं प्रति कारणं। तर्हि घटरूपं प्रति किं कारणं? घटः, कलशः, एवं वक्तुं शक्यते वा? दण्डस्य अपरं पदं किमर्थं वक्तव्यं? किं चीवरम् इति वा? दण्डः इत्येव अर्थो वा? दण्डः, चक्रं, कुलालः, अन्यत् किम्? कपालः, कपालं, कपालद्वयं, मृत्तिका, कुलालः, अन्यत् समाप्तं वा? घटत्वं वा? घटत्वं, दण्डत्वं वा? दण्डत्वं वा? अन्यथा सिद्धं चेत् कारणं न इति अर्थः। अन्यथा सिद्धम् इत्युक्ते कारणं न। इदानीम् एकम् अंशम् अत्र पश्यामः। मृत् घटस्य कारणं वा न वा? कारणमिति चिन्त्यते खलु? वेदान्तिनां मते मृत् घटस्य कारणं, तार्किकाणां मते मृत् घटस्य कारणं न। वेदान्तिनां मते मृत् घटस्य कारणं, तार्किकाणां मते मृत् घटस्य कारणं न। कारणं जानन्ति वा? मृत् घटस्य कारणं न इत्यस्य कारणं जानन्ति वा? तदेव उपादानकारणम् अपि नैयायिकमते मृत् न भवति। कुतः इत्युक्ते सामान्यतया यदा अहं कक्षायां वदामि मृत् घटस्य कारणं न, तदानीं सर्वेषाम् आश्चर्यम्। ओ, मृत् कारणं न वा? तर्हि कुलालः मृदं किमर्थम् उपादत्ते? एतावत्पर्यन्तम् अस्माकं भ्रान्तिर्वा? मृत् घटस्य कारणमेव न वा? मृदं विना घटः कर्तुं शक्यते वा? न शक्यते इति भाति खलु। सः पुनः तादृशः एव प्रश्नः। कुलालपितरं विना घटः कर्तुं शक्यते वा? कुलालपिता कारणमिति स्वीक्रियते वा? घटं प्रति कुलालपिता कारणं स्वीक्रियते वा? यदि कुलालपिता कारणं तर्हि पितामहोऽपि कारणम्। कुलालपिता कारणं न खलु? किमर्थं? यत् तत्र कारणं तदेव अत्रापि कारणं। मृत् किमर्थं कारणं न इत्युक्ते भवन्तः वदन्ति खलु कपालद्वयं कारणं। तर्हि मृत् किमर्थं कारणं? कपालद्वयं कारणं न वा? अथवा मृदेव कारणं भवतु, कपालद्वयं मास्तु वा? ऐदर् कपालद्वयं कारणं और् मृत् कारणं। द्वयोर्मध्ये एकमेव पर्याप्तं खलु। कपालद्वयस्य कारणत्वं वा स्वीकुर्वन्तु, मृदः कारणत्वं वा स्वीकुर्वन्तु, कपालद्वयमपि कारणं मृदपि कारणम् इति किमर्थम्? तर्हि इदानीं विनिगमनाविरहः वर्तते। इदं पदं श्रुतं वा?
विनिगमनाविरहः कोऽर्थः? पक्षपातिनी युक्तिर्नास्ति। मृदः कारणत्वे युक्तिरस्ति वा कपालद्वयस्य कारणत्वं स्वीकर्तव्यं वा? युक्तिः काचिदपेक्षिता खलु? वेदवाक्यमस्ति वा? घटस्य किं कारणम् इत्यत्र वेदवाक्यमस्ति वा? नास्ति। तर्हि युक्त्या खलु चिन्तनीयं। तर्हि मृदः कारणत्वं भवतु वा कपालद्वयस्य कारणत्वं भवतु वा इत्युक्ते कपालद्वयस्य कारणत्वम् एव स्वीकर्तव्यं, न तु मृदः इति तार्किकाणां निश्चयो वर्तते। यतो हि तार्किकैः आरम्भवादः स्वीकृतः अस्ति, परिणामवादः न स्वीकृतः अस्ति। आरम्भवादः इति पदं श्रुतं खलु? तर्हि आरम्भवादमतानुसारेण समवायिकारणं एट्लीस्ट् द्वयं भवेत्, मिनिमम् द्वयं भवेत्। एकेन परमाणुना किमपि कर्तुं न शक्यते। द्वाभ्यां परमाणुभ्यां द्व्यणुकम् आरभ्यते। एकं वस्तु समवायिकारणं न भवति। एकं वस्तु, इदानीं कपालद्वयं समवायिकारणमिति खलु? तर्हि एकं वस्तु समवायिकारणं न भवति। तर्हि मृत् कथं समवायिकारणं स्यात्? मृत् एका खलु? अवगम्यते वा? आरम्भवादः समीचीनो न वा इति अन्यः विचारः। किन्तु आरम्भवादः स्वीक्रियते चेत् समवायिकारणम् एकस्य नैव भवति। एट्लीस्ट् पटस्य तन्तवः अपेक्षितः। तन्तुः पटस्य समवायिकारणम् इति यद्यपि व्यवहारः अस्ति, किन्तु सामान्यतः ग्रन्थे तन्तवः इत्येव लिखन्ति। पटस्य समवायिकारणं किं? तन्तवः इति लिखन्ति। तन्तुः इति गौणप्रयोगः कर्तुं शक्येतापि, किन्तु एकस्तन्तुः कदापि कारणं न। सत्यं खलु? बहवः अपेक्षिताः, तत्रापि मिनिमम् 2 समवायिकारणं द्वयोः। अतः मया तदानीं कपालम् इति उच्यमानम् आसीत् खलु? कपालं न, कपालद्वयं। कपालद्वये आग्रहोऽपि नास्ति, कपालद्वयं त्रयम् इति मिनिमम् 2 अपेक्षितम्। अतः मृत् अन्यथा सिद्धा। सम्यक् वा? आरम्भवादं ये अभ्युपगच्छन्ति तेषां मते समवायिकारणम् एट्लीस्ट् 2 अपेक्षितम्। सम्यक् अवगतं? कोऽपि संशयः अस्ति? घटरूपस्य समवायिकारणं किम्? घटरूपस्य समवायिकारणं किम्? घटः खलु? घटद्वयं वा? इदानीं मया उक्तं समवायिकारणद्वयम् अपेक्षितमिति। इदानीमेव खलु उक्तं समवायिकारणद्वयम् अपेक्षितमिति। किं जातं? स्ववचनव्याघातः इति अस्य दोषस्य नाम। मया अधुनैव उक्तं मिनिमम् समवायिकारणद्वयम् अपेक्षितम्। अग्रिमे वाक्ये वदामि घटरूपस्य एकः घटः समवायिकारणं वा, घटद्वयं समवायिकारणं वा, कपालद्वयं समवायिकारणं वा इति चिन्तयन्तु। अस्तु वा? किञ्चित् 10 मिनिट्स् विरामः। तावत्पर्यन्तं फोन् अलौड् नास्ति, अन्यथा गूगल् सर्च् कुर्वन्तु इति वदामि स्म। किञ्चित् 5 मिनिट्स् विरामः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अधिगच्छति शास्त्रार्थः स्मरति श्रद्दधाति च यत्कृपालेशतस्तस्मै नमोस्तु गुरवे सदा। द्वयम् अपेक्षितम् इति खलु चिन्तितम्। तदुपरि मया प्रश्नः कृतः, घटरूपस्य समवायिकारणं किम्? एकः घटः वा, घटद्वयं वा? एकः एव घटः खलु घटरूपस्य समवायिकारणं। तर्हि पूर्वोक्तस्य नियमस्य किं जातम् इत्युक्ते
नियमः समीचीनः एव, किन्तु सः नियमः द्रव्यविषये। द्रव्यस्य समवायिकारणम् इति यदा प्रश्नः क्रियते तदानीं तस्य द्रव्यस्य अवयवाः तस्य समवायिकारणम्। अवयवः एकः समवायिकारणं न भवति, अवयवद्वयं त्रयम् अथवा अनेके अवयवाः अपेक्षिताः। रूपस्य विषये तथा नियमः नास्ति। रूपस्य समवायिकारणं किम् इत्युक्ते स्वाश्रयः द्रव्यम्। अवगम्यते? द्रव्यस्य समवायिकारणं किम्? स्व अवयवाः। गुणादीनां समवायिकारणं किम्? स्वाश्रयः द्रव्यम्। समवायिकारणं किम् इति प्रश्नः क्रियते चेत् किं चिन्तनीयम् इति जानन्ति वा? तत् समवायिकारणमिति तर्कसङ्ग्रहे उक्तं, किन्तु इतोपि सारल्येन अहं वदामि। कार्यं यत्र समवायसम्बन्धेन वर्तते तत् तस्य समवायिकारणम्। सम्यक् वा? इदं स्मर्तुम् अत्यन्तं सुकरं वर्तते। समवायिकारणं किम् इति यदा प्रश्नः क्रियते किं चिन्तनीयमस्ति? इदं कुत्र समवायसम्बन्धेन वर्तते? तदेव तस्य समवायिकारणं। सम्यक्? कार्यं यत्र समवायसम्बन्धेन वर्तते, तर्कसङ्ग्रहे उक्तं समवायसम्बन्धेन उत्पद्यते इति, तद् अवगन्तुं बालानां कश्चित् क्लेशः अस्ति। समवायसम्बन्धेन उत्पद्यते इत्युक्ते क्लिष्टं, समवायसम्बन्धेन वर्तते इति उच्यताम्। कार्यं यत्र समवायसम्बन्धेन वर्तते तत् तस्य समवायिकारणम्। सम्यक् अस्ति? तर्हि घटरूपस्य समवायिकारणं किम् इति प्रश्नः क्रियते चेत् किं चिन्तनीयमस्ति? घटरूपं कुत्र समवायसम्बन्धेन वर्तते इति चिन्तनीयम्। सम्यक् अवगन्तुं शक्यते? घटस्य समवायिकारणं किम् इत्युक्ते घटः कुत्र समवायसम्बन्धेन वर्तते। पटस्य समवायिकारणं किम् इत्युक्ते पटः क्व समवायसम्बन्धेन वर्तते इति चिन्तनीयम्। सम्यक् अस्ति? अयं सरलः मार्गः। इदानीम् अहं कस्यापि समवायिकारणं किम् इति पृच्छामि चेत् उत्तरं वक्तुं शक्यते? शक्यते खलु? अस्य शरीरस्य समवायिकारणं किम् इत्युक्ते हस्तपादादयः। अस्य शरीरस्य समवायिकारणं किम्? हस्तपादादयः। अस्य टेबल समवायिकारणं किम्? द्रव्यस्य समवायिकारणम् इत्युक्ते अवयवाः। सम्यक् खलु? अवगम्यते? घटरूपस्य समवायिकारणं किम्? पटरूपस्य समवायिकारणं किम्? हस्तपुस्तकसंयोगस्य समवायिकारणं किम्? इदानीं चिन्तयन्तु। इदं पुस्तकं न इति अहं जानामि, किन्तु चिन्तयन्तु। इदं पुस्तकम्, अयं हस्तः। हस्तपुस्तकसंयोगः उत्पन्नः खलु? समवायिकारणं किम् इति उच्यताम्। किं चिन्तनीयम्? घटरूपस्य समवायिकारणं न किम् इत्युक्ते किं चिन्तनीयम्? घटरूपं कुत्र समवायसम्बन्धेन वर्तते इति खलु चिन्तनीयम्। इदानीं हस्तपुस्तकसंयोगस्य समवायिकारणं किम् इत्युक्ते किं चिन्तनीयम्? किं चिन्तनीयम्? कुत्र समवायसम्बन्धेन वर्तते? हस्तपुस्तकसंयोगः कुत्र समवायसम्बन्धेन वर्तते? कुत्र संयोगः कुत्रापि समवायसम्बन्धेन न वर्तते वा? उभयत्र समवायसम्बन्धेन वर्तते वा? संयोगः गुणः, रूपम् अपि गुणः। संयोगः द्रव्यं न। द्रव्यं चेत् अवयवद्वये वर्तते, गुणश्चेत् स्वाश्रये द्रव्ये। किन्तु संयोगस्थले विशेषः। संयोगस्य आश्रयः द्रव्यद्वयं। किं कुर्मः? तर्हि द्वयमपि समवायिकारणम्। अवगतं वा? द्वयमपि समवायिकारणम्। अवगम्यते? इदं सर्वम् एक्सेप्शन्स् वर्तन्ते। अतः तेन क्रमेण अहम् आनयन्नस्मि पूर्वोक्तरीत्या जिज्ञासां वर्धयितुम्।
अन्यथा कार्यं यत्र समवेतं सद् जायते तत् समवायिकारणम् इत्युक्ते पर्याप्तं। किन्तु इदानीं मया एकः अंशः अपि स्मृतः। आचार्यजनानामपि कश्चित् लाभः अनया कक्षया भवितुम् अर्हति। पाठनक्रमः अवगन्तुं शक्यते खलु। तर्कसङ्ग्रहस्य मूलपङ्क्तिः तिष्ठतु, किन्तु पङ्क्तिं विनापि केनचित् क्रमेण स्वयं कल्पितेन क्रमेणापि पाठयितुं शक्यते इति एवं जिज्ञासाम् उत्पाद्य। सम्यक्, तर्हि इदानीं स्पष्टं वा? समवायसम्बन्धेन यत्र वर्तते तत् समवायिकारणं स्पष्टं। घटत्वस्य समवायिकारणं किम्? दुष्टम् उत्तरं, सम्यक् न श्रुतं। घटत्वस्य समवायिकारणं घटो वा? समवायिकारणं नाम किमिति चिन्तनीयम्? कुत्र समवायसम्बन्धेन इति खलु। घटत्वं कुत्र समवायसम्बन्धेन वर्तते? घटत्वं घटे समवायसम्बन्धेन वर्तते। एतावता घटत्वस्य समवायिकारणं घटः इति न। कुतः? यतोहि मया या पङ्क्तिरुक्ता सा श्रद्धया श्रोतव्या। कार्यं यत्र समवायसम्बन्धेन वर्तते तत् तस्य समवायिकारणम् इति खलु। घटत्वं कार्यमेव न, घटत्वं नित्यं खलु। घटत्वं जातिः, नित्यम् एकम् अनेकानुगतं सामान्यं। घटत्वं जातिः किल, घटत्वं नित्यं किल। घटत्वं नित्यमित्युक्ते कार्यं न। कार्यं नाम किम्? प्रागभावस्य प्रतियोगी। अनित्यः पदार्थः उत्पद्यते, सत्यं खलु। घटत्वस्य प्रागभावो भवति वा? न भवति। तर्हि घटत्वं प्रागभावप्रतियोगी न भवति। घटत्वे प्रागभावप्रतियोगित्वं नास्ति, घटत्वे कार्यत्वमेव नास्ति। तर्हि यद्यपि घटत्वं घटे समवायसम्बन्धेन वर्ततां, तथापि घटत्वस्य घटः समवायिकारणमिति न। अवगम्यते वा? पङ्क्तिं सम्यक् स्मरन्तु। कार्यं यत्र समवायसम्बन्धेन उत्पद्यते तदेव समवायिकारणम्। यत्र समवायसम्बन्धेन उत्पद्यते तत् तस्य समवायिकारणमिति मया न उक्तम्। कार्यत्वमपि अपेक्षितं। कार्यं यत्र समवायसम्बन्धेन वर्तते तत् तस्य समवायिकारणम्। तर्हि घटत्वस्य समवायिकारणं किम् इति प्रश्नः अनुचितः। कुतः? घटत्वं कुत्र समवायसम्बन्धेन वर्तते इति प्रष्टुं शक्यते। घटत्वं घटे समवायसम्बन्धेन वर्तते, किन्तु घटत्वस्य समवायिकारणं किम् इति प्रश्नः एव असमीचीनः। सम्यक् अवगतम्? चेर् वर्तते, तस्य समवायिकारणं किम्? तस्य अवयवाः। सम्यक् अवगन्तुं शक्यते खलु। ज्ञानस्य समवायिकारणं किम्? ज्ञानस्य समवायिकारणं किम्? ज्ञानं कुत्र समवायसम्बन्धेन वर्तते? आत्मनि। तर्हि आत्मा समवायिकारणम्। आकाशस्य समवायिकारणं किम्? प्रश्नः समीचीनः न। आकाशं नित्यं खलु, तर्हि तस्य समवायिकारणं न भवति। स्पष्टं वा? कन्सेप्ट् क्लियर्? समवायिकारणमित्युक्ते समवायसम्बन्धेन वर्तते, किन्तु कार्यं यत्र समवायसम्बन्धेन वर्तते तदेव तस्य समवायिकारणम्। स्पष्टमस्ति? तर्हि आरम्भवादः अङ्गीक्रियते चेत् कपालद्वयं घटस्य समवायिकारणं मृत् अन्यथा सिद्धा। एकया मृदा घटः निर्मातुं न शक्यते। सम्यक्? एकेन परमाणुना किमपि कर्तुं न शक्यते, परमाणुद्वयम् अपेक्षितम्। सम्यक्? आरम्भवादे अयं विशेषः। साङ्ख्यानां तु परिणामवादः मृदेव घटाकारेण परिणमते इति तैर्वक्तुं शक्यते। अतः साङ्ख्यानां मतं वा भवतु, वेदान्तिनां मतं वा भवतु, मृत् घटस्य कारणम् इति समीचीनः व्यवहारः। किन्तु तार्किकाणां मते मृत् घटस्य कारणमेव न। तत्र किमपि इमोशन् नापेक्षितं, केवलं युक्तिर्वर्तते। मृत् कारणमेव न, कथम् इति न। युक्तिः का? समवायिकारणद्वयम् अपेक्षितं द्रव्यं प्रति। सम्यक्? गुणं प्रति तु एकः समवायिकारणं भवति चेदपि क्लेशो नास्ति। संयोगादिस्थलेषु समवायिकारणद्वयमपि स्यात्। सम्यक्? कार्यं यत्र समवायसम्बन्धेन उत्पद्यते तत् तस्य समवायिकारणम्। घटस्य समवायिकारणं कपालद्वयम्। स्पष्टम्? अयं विचारः किमर्थम् आरब्धः? परामर्शजन्यत्वम् इति खलु चलति स्म।
तत्र मध्ये घटः किमर्थम् आगतः? हाँ, ध्वंसं प्रति परामर्शध्वंसं प्रति परामर्शः कारणं वा? अस्तु, घटध्वंसस्य समवायिकारणं किमिति उच्यताम्? तत्पर्याप्तम्। घटध्वंसस्य समवायिकारणं किम्? घटध्वंसः कुत्र समवायसम्बन्धेन घटध्वंसः जायते न वा इति प्रथमं पश्यन्तु। आकाशस्य किमपि समवायिकारणं नास्ति, यतोहि आकाशं न जायते। स्पष्टं? घटत्वस्य समवायिकारणं नास्ति, यतोहि घटत्वं न जायते, घटत्वं कार्यं न। किन्तु घटध्वंसस्तु जायते खलु, अथवा घटध्वंसः नित्यो वा? घटध्वंसः नित्यः न, तर्हि घटध्वंसस्य समवायिकारणं किम्? इत्युक्ते किं चिन्तनीयम्? घटध्वंसः कुत्र समवायसम्बन्धेन वर्तते इति चिन्तनीयं। कुत्र वर्तते घटध्वंसः समवायसम्बन्धेन? कुत्रापि न वर्तते। अभावः सर्वोऽपि स्वाधिकरणे स्वरूपसम्बन्धेन वर्तते। अभावः स्वाधिकरणे स्वरूपसम्बन्धेन वर्तते इति नियमः। घट समवायसम्बन्धः कुत्र भोः? पञ्चसु स्थलेषु खलु। गुणगुणिनोः, जातिव्यक्त्योः, क्रियाक्रियावतोः, अवयव अवयविनोः, विशेषनित्यद्रव्ययोः। तत्र ध्वंसः कुत्र अस्ति? नास्ति खलु। तर्हि घटध्वंसः कुत्र समवायसम्बन्धेन वर्तते? कुत्रापि न वर्तते। तर्हि घटध्वंसस्य समवायिकारणं नास्ति वा? नास्ति। तो अभावस्य उपादानकारणम् अपेक्षितं वा? अभावः इत्युक्ते किमपि अस्ति वा? तद् किमपि अस्ति चेत् तस्य अवयवाः वा किमपि उपादानं कारणं भवति, समवायिकारणं भवति। अभावस्य उपादानकारणं किमर्थं नास्ति? घटध्वंसस्य समवायिकारणं किमपि नास्ति। सर्वेषां दार्शनिकानां मते, केवलं तार्किकाणां मते इति न, सांख्यानां मते ध्वंसस्य उपादानकारणं नास्ति। सम्यक्? वेदान्तिनां मते? वेदान्तिनां मते उपादानकारणमस्ति वा? अत्र अद्यैव परिभाषाविषये अपि एका कक्षा भविष्यति इति जानन्ति वा? वेदान्तपरिभाषाम् अधिकृत्य एका कक्षा भवति। तत्रापि सर्वे आगच्छन्ति वा? तत्र केचन एव आगच्छन्ति खलु। तत्र वयं चिन्तयामः अभावस्यापि उपादानकारणं किमपि अस्ति न वा इति। यतोहि एकं हिण्ट् ददामि। मायायाः सकलजगदुपादानत्वमस्ति खलु। अभावं प्रति अपि माया उपादानं स्यान्न वा इति एकः विचारक्रमः तत्र वेदान्तशास्त्रे वर्तते, अद्वैतशास्त्रे वर्तते। अन्यैः दार्शनिकैः अभावस्य सोपादानकत्वं नाङ्गीकृतम्। इत्युक्ते तार्किकाणां मते अपि घटध्वंसस्य किमपि समवायिकारणं नास्ति। अवगतम्? कुतः नास्ति इत्युक्ते घटध्वंसः कुत्रापि समवायसम्बन्धेन न वर्तते इति। कार्यं यद्यपि घटध्वंसः कार्यं, तथापि कार्यं यत्र समवायसम्बन्धेन वर्तते सः खलु उपादानमिति उच्यते। घटध्वंसः कुत्रापि समवायसम्बन्धेन न वर्तते। घटध्वंसः केन सम्बन्धेन वर्तते? स्वरूपसम्बन्धेन वर्तते। घटध्वंसः स्वरूपसम्बन्धेन कुत्र वर्तते? तदे स्वाधिकरणं किम् इति प्रश्नः। घटः नास्ति भो, घटध्वंसः स्वाधिकरणे स्वरूपसम्बन्धेन वर्तते। सम्यक्? स्वाधिकरणं किम् इत्येव प्रश्नः। घटध्वंसस्य किम् अधिकरणं? घटध्वंसः कुत्र स्वरूपसम्बन्धेन वर्तते? अयूतसिद्धौ वा? तत्तु समवायस्थले। तर्हि अयम् एकः नूतनः अंशः आचार्यछात्राणां कृते अपि
न जानन्ति खलु? तर्हि लिखित्वा स्थापयन्तु। ध्वंसप्रागभावयोः स्वप्रतियोगि समवायिकारणवृत्तित्वम्। ध्वंसप्रागभावयोः स्वप्रतियोगि समवायिकारणवृत्तित्वम्। ध्वंसप्रागभावयोः स्वप्रतियोगि समवायिकारणवृत्तित्वम्। एकः नूतनः अंशः आचार्यच्छात्राणां कृते अद्य लब्धो वर्तते इति अस्याः कक्षायाः तान् प्रति साफल्यं वर्तते। वाक्यं जातम्, अर्थः अवगतो वा? घटध्वंसः कपाले स्वरूपसम्बन्धेन वर्तते इति। प्रागभावः ज्ञायते खलु? प्रागभाव, घटप्रागभावः ज्ञायते खलु इत्युक्ते तथा न प्रष्टव्यमासीत् मया। घटप्रागभावः ज्ञातुं शक्यते खलु? पर्वते वह्निः ज्ञातुं शक्यते? अनुमानप्रमाणेन पर्वते वह्निः ज्ञातुं शक्यते खलु? अनुमितेराकारः कः? पर्वतो वह्निमान् इति अनुमितेराकारः। एवमेव प्रागभावः ज्ञातुं शक्यते वा इति प्रश्नः। यदि ज्ञातुं शक्यते तर्हि ज्ञानस्य आकारः उच्यताम्। इह घटो भविष्यति इति ज्ञानस्य आकारः इति वदन्ति। सत्यं खलु? नैयायिकाः अपि तथैव वदन्ति, वेदान्तिनः अपि तथैव वदन्ति। इह घटो भविष्यति इति प्रतीत्या प्रागभावः विषयीक्रियते इति। सम्यक् इदं श्रुतं खलु? तर्कसङ्ग्रहे एव आगतम्। इह घटो भविष्यति। इह इत्युक्ते अत्र। कुत्र? अत्र। अत्र घटो भविष्यति वा? कुत्र घटो भविष्यति? इह इत्युक्ते कुत्र? मृदि इति वेदान्तिनां। कपालद्वये घटो भविष्यति। कपालद्वये घटप्रागभावो वर्तते। प्रागभावः कुत्र वर्तते? स्वप्रतियोगिनः यत् समवायिकारणं तत्र वर्तते। घटप्रागभावः कुत्र वर्तते? घटप्रागभावस्य यः प्रतियोगी घटः तस्य समवायिकारणं किं? कपालद्वयं तत्र वर्तते। सम्यक्? घटप्रागभावः कुत्र वर्तते? घटस्य यत् समवायिकारणं तत्र वर्तते इत्युक्ते कपालद्वये वर्तते। घटध्वंसः कुत्र वर्तते? कपालद्वये एव वर्तते। ध्वंसस्य यः प्रतियोगी, घटध्वंसस्य प्रतियोगी कः? घटः। तस्य समवायिकारणं किं? कपालद्वयं। तर्हि तत्र वर्तते। सम्यक्? तर्हि नियमः कः? ध्वंसप्रागभावयोः, स्व इत्युक्ते ध्वंसो वा प्रागभावो वा, स्वप्रतियोगी समवायिकारणवृत्तित्वं। स्पष्टम्? अवगम्यते खलु? तर्हि इह घटो भविष्यति इत्यत्र इह इति पदेन कपालद्वयम्। अत्र दृष्ट्वा वक्तुं शक्यते वा इह घटो भविष्यति इति? न वक्तुं शक्यते। सकलापि घटसामग्री तत्र वर्तते, कुलालोपि उपविष्टो वर्तते, इतः परं सा करिष्यति चेत् इह कपालद्वये घटो भविष्यति इति प्रतीतिर्जायते। सम्यक् अवगतम्? ध्वंसप्रागभावयोः स्वप्रतियोगी समवायिकारण समवायिदेशवृत्तित्वम् इति पुस्तकेषु अस्ति। समवायिकारणवृत्तित्वम् इत्येव तस्य अर्थः। स्पष्टम्? तर्हि इदानीं कः प्रश्नः? घटध्वंसः कुत्र वर्तते? कपालद्वये वर्तते। घटध्वंसस्य किमपि समवायिकारणं नास्ति, यतोहि घटध्वंसः स्वरूपसम्बन्धेन कपालद्वये वर्तते। कार्यं यत्र समवायसम्बन्धेन वर्तते तत् समवायिकारणमिति उच्यते। घटध्वंसः कुत्रापि समवायसम्बन्धेन न वर्तते इति कृत्वा घटध्वंसस्य किमपि समवायिकारणं नास्ति, यतोहि अभावस्य समवायिकारणं न भवति। अभावः कुत्रापि समवायसम्बन्धेन नास्ति। स्पष्टम्? अयमेकः अंशः। द्वितीयः अंशः ध्वंसं प्रति प्रतियोगी कारणं। ध्वंसं प्रति प्रतियोगी कारणं, प्रतियोगी अपि कारणम् इति समीचीनं वाक्यम्।
प्रतियोगी एव कारणमिति न, ध्वंसं प्रति प्रतियोगी अपि कारणं। सम्यक् खलु? घटध्वंसं प्रति घटोऽपि कारणं। कुतः? कार्यनियतपूर्ववृत्तित्वं वर्तते इति कृत्वा। कारणमित्युक्ते कार्यनियतपूर्ववृत्तित्वं यस्य वर्तते, अनन्यथा सिद्धत्वे सति कार्यनियतपूर्ववृत्तित्वं यस्य वर्तते तत् कारणं खलु। बालानां बोधाय कथं वक्तव्यमित्युक्ते एतैः यथा उक्तं तथा घट एव न स्यात् चेत् घटध्वंसो भवेद्वा? प्रथमतः घटः अपेक्षितः खलु। इत्युक्ते पूर्वस्मिन् क्षणे घटः अस्ति चेत् अग्रिमे क्षणे घटध्वंसः स्यात्। घट एव नास्ति चेत् कस्य ध्वंसः? तदेव शास्त्रीयया भाषया वक्तव्यं चेत् नियतपूर्ववृत्तित्वं घटस्य अस्ति, तर्हि कारणत्वम् अस्ति। सम्यक् वा? तर्हि घटध्वंसं प्रति घटोऽपि कारणम् अवगम्यते। तद्वत् परामर्शध्वंसं प्रति परामर्शोऽपि कारणम्। तर्हि परामर्शजन्यत्वं कुत्र अस्ति? परामर्शध्वंसे अस्ति। परामर्शजन्यत्वं परामर्शध्वंसे अस्ति। सम्यक् अवगतं वा? तर्हि परामर्शजन्यत्वम् अनुमितेर्लक्षणम् इत्येतावदेव उच्यते चेत् परामर्शध्वंसे अतिव्याप्तिः स्यात्। तद्वारणार्थं ज्ञानत्वम् इत्यपि योजनीयम्। सम्यक्? ज्ञानत्वमात्रोक्तौ प्रत्यक्षादौ अतिव्याप्तिः, तद्वारणार्थं परामर्शजन्यत्वं, परामर्शजन्यत्वमात्रोक्तौ परामर्शध्वंसे अतिव्याप्तिः, तद्वारणार्थं ज्ञानत्वं। तथा च किं लक्षणं सिद्धम्? ज्ञानत्वम् अनुमितेर्लक्षणम्। सम्यक् अस्ति वा इदं लक्षणम्? अथवा कुत्रचित् दोषो भवति वा? परामर्शजन्याः के पदार्थाः भवितुम् अर्हन्ति इति जानन्ति वा? परामर्शजन्याः कति पदार्थाः भवद्भिः गणयितुं शक्यन्ते? पदार्थद्वयं तु ज्ञायते एव। परामर्शजन्या अनुमितिरपि भवति, परामर्शजन्यः परामर्शध्वंसोऽपि भवति। उभयोः सङ्ग्रहः जातः। इतोपि अन्ये केऽपि पदार्थाः सन्ति वा ये परामर्शात् जायन्ते? इदं वदन्तु। परामर्शः अनुभवात्मकं ज्ञानं वा स्मृत्यात्मकं ज्ञानं वा? परामर्शः इति एकं ज्ञानम् इति जानन्ति खलु? परामर्शज्ञानम् इति वा उच्यतां, परामर्शः इति वा उच्यतां, ज्ञानं खलु तत्? ज्ञानं न वा? तर्हि तत् किम्? अनुभवात्मकं ज्ञानं वा स्मरणात्मकं ज्ञानं वा? स्मृतिर्वा अनुभवो वा इति? स्मृतिः वा? परामर्शः इत्युक्ते किमपि स्मर्यते वा? किं स्मर्यते? तद् व्याप्तिस्मरणमिति अन्यत्। व्याप्तिः स्मर्यते भोः। अनुमितेः क्रमं जानन्ति वा? स्वार्थानुमितेः क्रमं जानन्ति वा? हाउ मेनी स्टेप्स आर देयर? इंग्लिश अवगच्छन्ति वा? मध्ये मध्ये इंग्लिश वदामि चेत् चलति वा? चलति खलु? मम न चलति खलु? मम नागच्छति। यत्र आगच्छति तत् अहं वदामि। वाट् इस् युवर् नेम् इति प्रष्टुं शक्यते। किन्तु परामर्शजन्यज्ञानम् अनुमितिः ट्रान्स्लेट् करोतु इत्युक्ते न शक्यते। शक्यते वा? Knowledge which is born out of paramarsa is called as inference इति। किम् अवगन्तुं शक्यते वा? पारिभाषिकपदानां किमपि तैरपि एकं पारिभाषिकं पदं स्थापितम्। अनुमितिः नाम इन्फरेन्स्, अर्थापत्तिः नाम कन्क्लूजन्,
शाब्दबोधः इति वर्बल् टेस्टिमोनि. प्रत्यक्षम् इत्युक्ते पर्सेप्शन्. कथं क्लिष्टं पदमस्ति. ही पर्सीव्ड् अ पाट्, तेन घटो दृष्टः इति. इंग्लिश मध्ये ट्रान्स्लेशन् इत्युक्ते सर्वदा क्लिष्टं. शास्त्र तत्रापि नैयायिकग्रन्थ अवच्छेदकस्य पदमेव नास्ति तेषां निकटे. किं लिखन्ति इति न ज्ञायते. डिस्टिंक्टिव् एड्जंक्ट् इति अवच्छेदकं नाम इदं पदम्. भेदको धर्मः इति डिस्टिंक्टिव् एड्जंक्ट् इति. अस्तु, इदं मध्ये किञ्चित् उक्तं मया, तत्र महती श्रद्धा न क्रियतां. मध्ये मध्ये एवं जोक् कर्तुं शक्यते खलु. मम क्लेशः कः इत्युक्ते तद् रेकार्डिङ्ग् कः पश्यति इति. केरळेभ्यः आगत्य हाफ् एन् अवर् जोक्स्, हाफ् एन् अवर् क्लास्, सम्यक् भवति वा? कुत्रापि न यच्छन्तु. परामर्शजन्याः के पदार्थाः भोः. हा, तत् तिष्ठतु. स्वार्थानुमितेः क्रमः कः? फस्ट् स्टेप् किं? प्रथमं सोपानं किं? व्याप्तिग्रहणं. प्रथमं सोपानम् इदमेव, व्याप्तिग्रहणं. व्याप्तिग्रहणं कुत्र भवति? दृष्टान्ते महानसादौ व्याप्तिग्रहणं भवति. व्याप्तेराकारः कः? यत्र यत्र धूमः तत्र तत्र वह्निः. संक्षेपेण वक्तव्यं चेत् वह्निव्याप्यो धूमः. सम्यक् वा? शास्त्री फस्ट् इयर् मध्ये किं वक्तव्यं? यत्र यत्र धूमः तत्र तत्र वह्निः. शास्त्री सेकेण्ड् इयर् मध्ये किं वक्तव्यं? वह्निव्याप्यो धूमः इति. सम्यक्. आचार्यस्तरे किं वक्तव्यं? नैव वक्तव्यम्. आचार्यस्तरे तर्कसङ्ग्रहः किमर्थं पठनीयः? न्यायशास्त्रे यदि आचार्यपदवी प्राप्तव्या अस्ति तर्हि किञ्चित् अवच्छेदकावच्छिन्नं वक्तव्यं स्यात्. किन्तु अस्माकं तु एतावत् पर्याप्तं. मुक्तावल्याम् अस्ति, तदनन्तरं पश्यामः. तर्कसङ्ग्रहे ये अधिकारिणः तेषां कृते वह्निव्याप्यो धूमः. सम्यक्. व्याप्तेराकारः कः? यत्र यत्र धूमः तत्र तत्र वह्निः. व्याप्तिग्रहणमित्युक्ते अनुभवात्मकं ज्ञानं. तत्र महानसादौ व्याप्तिं गृह्णाति. गृह्णाति इत्युक्ते न गृह्णाति, जानाति, अनुभवति इत्याशयः. सम्यक्. स्पष्टं? फस्ट् स्टेप् व्याप्तिग्रहणं. तत्र व्याप्तिविषयकम् अनुभवात्मकं ज्ञानं वर्तते. अस्तु, सेकेण्ड् स्टेप् किं? द्वितीयं सोपानं किं? पक्षधर्मता ज्ञानम् इत्युक्ते मध्ये महत् व्यवधानं वर्तते. व्याप्तिग्रहणं कदाचित् प्रागेव सम्पन्नमस्ति. इदानीं पर्वतं गच्छन् पर्वते धूमं पश्यति इति अस्ति. सम्यक् वा? अनन्तरं कदाचित् व्याप्तिं गृहीत्वा डैरेक्ट् पर्वतं प्रति न गच्छति. व्याप्तिं गृहीत्वा व्याप्तिग्रहो जातः. सम्यक्. अनन्तरं कदाचित् पर्वतं गच्छन् पर्वते धूमं पश्यति. तदानीं पक्षधर्मता ज्ञानं जायते. धूमादेः पक्षादिवृत्तित्वं जानाति. पक्षधर्मता ज्ञानस्य आकारः कः? धूमवान् पर्वतः, पर्वतो धूमवान्. सम्यक्. तर्हि इदं द्वितीयं स्टेप्. वस्तुतः फस्ट् स्टेप् एव. इत्युक्ते व्याप्तिग्रहः बहु कालात् प्राक् जातः. सः इदानीम् अस्ति वा? व्याप्तिग्रहः इदानीम् अस्ति वा? यदा अयं देवदत्तः पर्वतं गच्छन् धूमं पश्यति, पर्वतो धूमवान् इत्याकारकं पक्षधर्मता ज्ञानं यस्मिन् क्षणे जायते तस्मिन् क्षणे व्याप्तिग्रहः वर्तते वा? नष्टो वा? अस्ति वा नष्टो वा? व्याप्तिग्रहः अस्ति वा? व्याप्तिग्रहः नित्यो वा? तद्दिने व्याप्तिग्रहो जातः महानसादौ, इतः परं मरणपर्यन्तं तिष्ठति वा? व्याप्तिग्रहः इत्युक्ते व्याप्तिविषयकम् अनुभवात्मकं ज्ञानं खलु. तत्तु नश्यति भोः.
तदस्तु स्मर्यते इति अस्तु व्याप्तिग्रहः अधुना अस्ति वा ग्रहो नास्ति कुतः कुतः व्याप्तिग्रहः उत्पन्नः नष्टोपि नष्टः खलु ज्ञानं नित्यं वा आत्मनि समवायसम्बन्धेन व्याप्तिग्रहः उत्पन्नः सम्यक् खलु वाक्यं सम्यक् ज्ञानं समवायसम्बन्धेन आत्मनि जायते अनन्तरं किं भवति आत्मनि नित्यम् अनुवर्तते वा किं भवति ज्ञानं क्षणिकं नश्यति किमर्थं नियमः कः उत्पन्नं द्रव्यं ज्ञानं द्रव्यं वा ज्ञानं तु गुणः समीचीनः प्रश्नः खलु व्याप्तिग्रहः जातः किन्तु यदा सः पर्वते धूमं पश्यति तदानीं व्याप्तिग्रहः अस्ति वा इति उच्यताम् नास्ति कुतः ज्ञानं किल ज्ञानं क्षणिकं क्षणद्वयावस्थायि तृतीये क्षणे नश्यति नियमं न जानन्ति चेत् द्वितीयः अंशः लभ्यते आचार्यछात्राणां लिखन्तु योग्य विभु विशेष गुणानां स्वोत्तरवर्ति गुणनाश्यत्वम् इति नियमः ज्ञातं वा तर्हि ज्ञातज्ञापकत्वात् मम वचनम् अनुवादः न तु प्रमापकम् योग्य विभु विशेष गुणानां स्वोत्तरवर्ति गुणनाश्यत्वम् योग्य विभु विशेष गुणानां स्वोत्तरवर्ति गुणनाश्यत्वम् पुस्तकं नास्ति चेत् अयं क्लेशः मया यद्यत् स्मर्यते तदहं केनचित् क्रमेण वदन्नस्मि किमपि पुस्तकं नास्ति प्रसङ्गागतं सर्वम् उच्यते शक्यते खलु नाम 5 दिनानां नाम अनन्तरं किं पठितं तर्कसङ्ग्रहः पठितो न मुक्तावली न किं पठितं किञ्चित् श्रुतं ज्ञानम् उत्पद्यते खलु तच्च क्षणिकं खलु एतन्नियमानुरोधेन तत्र नियमस्य कः अर्थः योग्याः ये विभुद्रव्याणां विशेषगुणाः तेषां स्वोत्तरवर्तिगुणेन नाशो भवति इति शब्दः आकाशस्य गुणः सत्यं सत्यं खलु शब्दः योग्योऽपि योग्यः इत्युक्ते प्रत्यक्षयोग्यः शब्दः प्रत्यक्षयोग्यः श्रवणेन्द्रियेण गृह्यते तस्य शब्दस्य अयं स्वभावः द्वितीयेन शब्देन सह नश्यति स्वोत्तरवर्तिना गुणेन तस्य नाशो भवति योग्याः ये विभुद्रव्याणाम् आकाशं विभुद्रव्यं खलु तर्हि विभुद्रव्यस्य आकाशस्य यः योग्यो गुणः शब्दः तस्य शब्दस्य स्वोत्तरवर्तिना गुणेन नाशो भवति सम्यक् एवमेव ज्ञानम् आत्मनः योग्यो गुणः तद् योग्यः गुणः इति किमर्थम् उक्तम् इत्युक्ते आत्मनि अन्येपि गुणाः सन्ति संस्कारः धर्मः अधर्मः एतेषां नाशो न भवति योग्यानां गुणानामेव नाशो भवति धर्मः योग्यो वा धर्मः पुण्यं विहितं कर्म क्रियते चेत् आत्मनि धर्माख्यः कश्चित् गुणः समवायसम्बन्धेन जायते निषिद्धं कर्म आचर्यते चेत् पापम् अधर्मः आत्मनि जायते सत्यं खलु अदृष्टम् इति पदेन व्यवहारः अस्ति लोकव्यवहारे पुण्यं पापम् इति पदं प्रयुज्यते विहितं कर्म क्रियते चेत् पुण्यं जायते निषिद्धं कर्म क्रियते चेत् पापं जायते कुत्र जायते समवायसम्बन्धेन आत्मनि जायते सम्यक् तत्क्षणद्वये नश्यति चेत् किं प्रयोजनं मया महता धनव्ययेन महता परिश्रमेण स्वर्गकामो यजेत इति वाक्यविहितः यागः अनुष्ठितः पुण्यमुत्पन्नं क्षणद्वये नष्टम् इत्युक्ते सम्यक् भवति वा
न भवति खलु। सम्यक् कदा भवेत्? मया निषिद्धं कर्म कृतं, पापमुत्पन्नं, क्षणद्वयेन नष्टम् इत्युक्ते सम्यक् भवेत्। अवगम्यते? किन्तु धर्माधर्मौ योग्यौ न खलु, अतः तेषां क्षणिकत्वं नास्ति। योग्याः ये विभुविशेषगुणाः तेषामेव स्वोत्तरवर्तिगुणनाश्यत्वं वर्तते। संस्कारस्य वा धर्मस्य वा अधर्मस्य वा नाशो नास्ति। ते फलपर्यन्तं तिष्ठन्ति, फलं जनयित्वैव तेषां नाशः। अवगम्यते? तर्हि उदाहरणं किं? शब्दः स्वोत्तरवर्तिना शब्देन नश्यति। एवमेव ज्ञानमपि आत्मनि समवायसम्बन्धेन जायते, सः उत्पत्तिक्षणः, द्वितीयक्षणे तिष्ठति, स्थितिक्षणः, तृतीयक्षणे नश्यति। सम्यक्। तर्हि व्याप्तिग्रहः यदा जातः महानसादौ, ततः परं क्षणद्वये नश्यति, पुनः व्याप्तिग्रहो नास्ति। किमस्ति तर्हि? संस्कारो वर्तते। व्याप्तिग्रहः इति व्याप्तिविषयकम् अनुभवात्मकं ज्ञानं खलु। सः अनुभवः स्वसमानविषयकं संस्कारं जनयति। संस्कारस्तु नित्यं तिष्ठति, फलपर्यन्तं, स्मृतिम् उत्पाद्यैव नश्यति। अवगम्यते वा? तर्हि व्याप्तिग्रहो नास्ति। यदा पर्वते धूमं पश्यति, यदा पक्षधर्मता ज्ञानं जायते, तदानीं व्याप्तिग्रहः अस्ति वा? ग्रहो नास्ति। सम्यक्। ग्रहस्तु कदाचित् पूर्वं जातः, सः ग्रहः किं कृतवान्? स्वसमानविषयकं संस्कारम् आत्मनि आहितवान्। सम्यक्। सः नष्टोऽपि, इदानीं तद्विषयकः संस्कारो वर्तते। स्पष्टम्? इदानीं सः पर्वते धूमं पश्यति, पर्वतो धूमवान् इत्याकारकं पक्षधर्मता ज्ञानं जायते। सम्यक् अस्ति? अग्रे किं भवति? इतः परं व्याप्तिस्मरणं भवति। पश्यतु, इतः परं व्याप्तिस्मरणं। किमर्थं? धूमं दृष्ट्वा व्याप्तिं स्मरति इति तत्र तर्कसङ्ग्रहे अस्ति। धूमं दृष्ट्वा व्याप्तिं किमर्थं स्मरति? धूमं दृष्ट्वा मातरं स्मरतु। न बहवः संस्काराः सन्ति खलु। किम् एकः, किं व्याप्तिसंस्कारः एव वर्तते वा? अन्येपि संस्काराः सन्ति खलु। यो यः अनुभवः उत्पन्नः, सः अनुभवः स्वसमानविषयकं संस्कारम् उत्पाद्यैव नश्यति खलु। तर्हि अनेके अनन्ताः संस्काराः आत्मनि सन्ति। तर्हि धूमं दृष्ट्वा व्याप्तिमेव कुतः स्मरति? एकसम्बन्धिज्ञानम् अपरसम्बन्धिनः स्मारकम् इति नियमः। व्याप्तिः इत्युक्ते धूमवह्न्योः सम्बन्धः खलु। तर्हि धूमः इति एकः सम्बन्धी दृष्टः चेत् अपरस्य सम्बन्धिनः स्मरणं भवति। सम्यक् वा? अवगम्यते? मातुः स्मरणमपि स्यात्। महानसादौ माता पाकं करोति, तत्काले धूमः अस्ति इति मात्रा सह तत्र सम्बन्धः गृहीतः चेत् मातुः स्मरणमपि स्यात्, न स्यादिति न। किन्तु एकसम्बन्धिज्ञानम् अपरस्य सम्बन्धिनः स्मारकम् इति नियमानुरोधेन पर्वते धूमं दृष्ट्वा व्याप्तिं स्मरति। व्याप्तिविषयकं स्मरणात्मकं ज्ञानं। तर्हि इदं थर्ड स्टेप् खलु। पूर्वं व्याप्तिग्रहः, अनन्तरं पक्षधर्मता ज्ञानम्, अनन्तरं व्याप्तिस्मरणम्। अग्रे किम्? परामर्शः। सत्यं खलु? व्याप्तिविशिष्ट पक्षधर्मता ज्ञानम् इति खलु। व्याप्तिविशिष्ट पक्षधर्मता ज्ञानं परामर्शः। धूम वह्निव्याप्यो धूमः इति व्याप्तिस्मरणम्। पक्षधर्मता पर्वतो धूमवान्। सम्यक् खलु? तर्हि वह्निव्याप्य धूमवान् पर्वतः इति परामर्शो जायते। सम्यक्। फोर्थ स्टेप् जातं वा? पश्चात् पर्वतो वह्निमान् इति अनुमितिः जायते। स्वार्थानुमितिक्रमः अवगतः। फस्ट् स्टेप् व्याप्तिग्रहणं, तद् बहु व्यवहितं वर्तते। व्याप्तिग्रहो जातः, सः ग्रहः किं करोति? स्वसमानविषयकं संस्कारम् आत्मनि आदधाति, नश्यति च। सम्यक्।
तर्हि तद्व्याप्तिग्रहणवेला या अस्ति अथवा व्याप्तिग्रहः यः वर्तते तस्य गणनम् इतः परं न कुर्वन्तु, तद् बहु दूरे अस्ति। इदानीम् अनुमितिप्रक्रियायां फस्ट् स्टेप् पर्वते धूमं पश्यति, सेकेण्ड् स्टेप् व्याप्तिं स्मरति, थर्ड् स्टेप् परामर्शो जायते, अतः एव परामर्शस्य तृतीयलिङ्गपरामर्शः इति नाम। परामर्शस्य तृतीयलिङ्गपरामर्शः इति, तृतीयवारं लिङ्गविषयकं ज्ञानं, लिङ्गं नाम हेतुः। प्रथमवारं पर्वतो धूमवान् इत्यत्र धूमः विषयः, तर्हि तत् प्रथमं धूमविषयकं ज्ञानम्। अनन्तरं व्याप्तिस्मरणं वर्तते, वह्निः व्याप्यो धूमः, यथा अनुभूतं तथैव स्मर्यते। यदि अनुभवस्य आकारः यत्र यत्र धूमः तत्र तत्र वह्निः, तर्हि स्मरणस्यापि आकारः यत्र यत्र धूमः तत्र तत्र वह्निः। सम्यक्, तर्हि अत्रापि धूमः विषयः, तर्हि द्वितीयं धूमविषयकं ज्ञानम्। अनन्तरं तृतीयं किं? तृतीयलिङ्गपरामर्शः। सम्यक्, वह्निः व्याप्य धूमवान् अयं पर्वतः, अत एव परामर्शस्य तृतीयलिङ्गपरामर्शः इति नाम। चतुर्थं सोपानं किम्? अनुमितिर्जायते, पर्वतो वह्निमान् इत्याकारिका अनुमितिर्जायते। इयमस्ति सामान्यतः, इयम् अस्ति स्वार्थानुमितिप्रक्रिया। सम्यक् अवगतं वा? अवगम्यते? तर्हि परामर्शजन्यं ज्ञानम् अनुमितिः। सम्यक् अस्ति? सम्यक् अस्ति खलु? तर्हि इदानीं परामर्शजन्यत्वम् अनुमितौ अस्ति, परामर्शजन्यत्वं परामर्शध्वंसेऽपि अस्ति। अस्माकं पुरतः प्रश्नः अस्ति, अन्ये केचन पदार्थाः सन्ति वा ये परामर्शजन्याः भवन्ति? परामर्शः अनुमितिं प्रति कारणम् अवगतं, परामर्शः परामर्शध्वंसं प्रति कारणम् इति अवगतं, परामर्शः अन्यं कञ्चित् प्रति कारणं भवति वा इति प्रश्नः। अथवा पदार्थद्वयम् एव परामर्शात् उत्पद्यते, परामर्शः उभयोरेव कारणम् इति वा? अन्ये केऽपि पदार्थाः सन्ति वा परामर्शजन्याः इति प्रश्नः। पश्यतु, अत्र घटो वर्तते, घटेन्द्रियसन्निकर्षे जाते सति अयं घटः इत्याकारकं घटज्ञानं जायते। सम्यक्, तज्ज्ञानं क्षणद्वयं तिष्ठति, अनन्तरं नश्यति। किं जनयित्वा नश्यति? संस्कारं जनयति खलु। अनुभवात्मकं ज्ञानं किं करोति? स्वसमानविषयकं संस्कारं जनयति न वा? तर्हि परामर्शः इति एकम् अनुभवात्मकं ज्ञानं खलु। परामर्शः अपि अनुभवात्मकं ज्ञानं खलु। तर्हि परामर्शः अपि परामर्शसंस्कारं जनयेन्न वा? अवगम्यते वा? घटानुभवः यथा घटसंस्कारं जनयति, तद्वत् परामर्शोऽपि एकम् अनुभवात्मकं ज्ञानं किल। तर्हि परामर्शः किं करोति? परामर्शसंस्कारं जनयेत्, कुतो न जनयेत्? सम्यक्, तर्हि परामर्शसंस्कारः परामर्शजन्यो न वा? परामर्शः परामर्शसंस्कारस्य जनकः, तर्हि परामर्शसंस्कारः परामर्शजन्यो न वा? अस्ति खलु। तर्हि तृतीयः पदार्थः लब्धः, परामर्शजन्यः। परामर्शजन्या अनुमितिः, परामर्शजन्यः परामर्शध्वंसः, परामर्शजन्यः परामर्शसंस्कारः। सम्यक्, इतोपि एकः पदार्थः अस्ति परामर्शजन्यः। समानमुदाहरणं, घटेन्द्रियसन्निकर्षे जाते सति अयं घटः इत्याकारकं व्यवसायात्मकं ज्ञानम् उत्पन्नम्। मया बहु हिंट दत्तं भोः। अयं घटः इति व्यवसायात्मकं ज्ञानम् उत्पन्नम्। अग्रिमे क्षणे किं सम्भाव्यते? घटमहं जानामि इति अनुव्यवसायात्मकं ज्ञानं द्वितीयक्षणे भवितुम् अर्हति। सम्यक् खलु। आदौ प्रथमे क्षणे व्यवसायात्मकं ज्ञानं, द्वितीयक्षणे अनुव्यवसायो जायते। तर्हि अनुव्यवसायं प्रति किं कारणं? व्यवसायोऽपि कारणं। सम्यक् सम्यक् खलु। तर्हि परामर्शः परामर्शविषयकम् अनुव्यवसायं जनयेत् खलु। अवगम्यते वा? घटव्यवसायः, घटविषयकं व्यवसायात्मकं ज्ञानं
अनुव्यवसायं यथा जनयति तद्वत् परामर्शः अपि स्वसमानविषयकम् अथवा स्वविषयकम् अनुव्यवसायं जनयेत्। सम्यक् खलु? तर्हि परामर्शजन्यः परामर्श अनुव्यवसायोऽपि। अहं किं कुर्वन्नस्मि इति ज्ञायते वा? परामर्शजन्याः के पदार्थाः भवितुम् अर्हन्ति इति चिन्तयन्नस्मि। अवगम्यते? परामर्शजन्या अनुमितिः, परामर्शजन्यः परामर्शध्वंसः, परामर्शजन्यः परामर्शसंस्कारः, परामर्शजन्यः परामर्श अनुव्यवसायः। सम्यक्? तर्हि चत्वारः पदार्थाः सन्ति परामर्शजन्याः। अवगतम्? तर्हि परामर्शजन्यत्वम् अनुमितेर्लक्षणम् इत्युक्ते सम्यक् वा? परामर्शजन्यत्वम् अनुमितेर्लक्षणम् इत्युक्ते अनुमितौ यथा परामर्शजन्यत्वम् अस्ति तद्वत् कुत्र कुत्र अस्ति? परामर्शध्वंसे अपि परामर्शजन्यत्वम् अस्ति, परामर्श संस्कारे अपि परामर्शजन्यत्वम् अस्ति, परामर्श अनुव्यवसाये अपि परामर्शजन्यत्वम् अस्ति। तर्हि त्रिषु अतिव्याप्तिर्भवेत्। परामर्शजन्यत्वम् अनुमितेर्लक्षणम् इति उच्यते चेत् त्रिषु अतिव्याप्तिर्भवेत्। किन्तु तद्वारणार्थम् अस्माभिः उपायः कृतः खलु। ज्ञानत्वम् इति भवतु। परामर्शध्वंसे ज्ञानत्वम् अस्ति वा? नास्ति। परामर्शसंस्कारे ज्ञानत्वम् अस्ति वा? संस्कारे ज्ञानत्वं भवति वा? ज्ञाने खलु ज्ञानत्वं। ज्ञानमिति अन्यो गुणः, संस्कारः इति अन्यो गुणः। संस्कारे ज्ञानत्वं नास्ति। तर्हि ज्ञानत्वम् इति दलं योज्यते चेत् परामर्शे ध्वंसे अतिव्याप्तिर्वारयितुं शक्यते, परामर्श संस्कारे अतिव्याप्तिर्वारयितुं शक्यते, किन्तु परामर्श अनुव्यवसायोपि ज्ञानमेव खलु। अवगम्यते वा? परामर्श अनुव्यवसायः इति तादृशः पदार्थः यत्र ज्ञानत्वम् अपि अस्ति, परामर्शजन्यत्वम् अपि अस्ति। सम्यक्? बहु क्लिष्टं नास्ति, अत्यन्तं सरलमिदं। पश्यन्तु किमासीत्? अनुमितेर्लक्षणं किम् इति पृष्टम्। परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। ज्ञानत्वमात्रोक्तौ प्रत्यक्षादौ अतिव्याप्तिः, तद्वारणार्थं परामर्शजन्यत्वम्। भोः अवगम्यते न वा? परामर्शजन्यत्वमात्रोक्तौ परामर्शध्वंसे परामर्शसंस्कारे च अतिव्याप्तिः, तद्वारणार्थं ज्ञानत्वम् इति दलं योजितं। तथा च अनुमितेर्लक्षणं किम्? परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणं। ननु तथापि परामर्श अनुव्यवसाय अतिव्याप्तिरस्त्येव इति स्थितिः। सम्यक् वा? परामर्श अनुव्यवसाये परामर्शजन्यत्वम् अपि अस्ति, ज्ञानत्वम् अपि अस्ति। तर्हि अनुमितेर्लक्षणम् अतिव्याप्तं वर्तते। सम्यक्? किं कुर्मः? अतिव्याप्तिवारणार्थं यत्नः कर्तव्यः खलु। तर्कसङ्ग्रहे किमुक्तं? परामर्शजन्यं ज्ञानम् अनुमितिः इति उक्तं। तर्हि अनुमितेर्लक्षणं किं? परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। अनुमितौ समन्वयो भवति, किन्तु लक्ष्यभिन्ने परामर्श अनुव्यवसाये अपि समन्वयो भवति खलु। अतिव्याप्तिः। तर्हि किं कुर्मः? एकः उपायः अस्ति। परामर्श अनुव्यवसाय भिन्नत्वे सति, एवं श्रुतं वा? यत्र अतिव्याप्तिर्भवति तद्भिन्नत्वं योजयन्तु। सम्यक् खलु? तर्हि इदानीम् अनुमितेर्लक्षणं किं वक्तव्यं? परामर्श अनुव्यवसाय भिन्नत्वे सति परामर्शजन्यत्वे सति ज्ञानत्वं। सम्यक् अस्ति खलु? सम्यक् अस्ति वा? अतिव्याप्तिर्भवति वा इतः परं? परामर्श अनुव्यवसाये अतिव्याप्तिर्भवति वा? यदि अनुमितेर्लक्षणं किम् इत्युक्ते परामर्श अनुव्यवसाय भिन्नत्वे सति परामर्शजन्यत्वे सति ज्ञानत्वम् इति यदि लक्षणं क्रियते तर्हि कुत्रापि अतिव्याप्तिर्भवति वा? न भवति। तर्हि इदं लक्षणं समीचीनम् इति कुतः न स्वीकुर्वन्ति? समीचीनं लक्षणं खलु। दीर्घमस्ति, कण्ठस्थीकरणार्थं क्लेशः अस्ति वा? अस्ति वा? एकस्मिन् लक्षणे
कति दलानि भवेयुः इत्यत्र कोऽपि नियमः अस्ति वा? नास्ति खलु। तर्हि यत्र यत्र अतिव्याप्तिर्भवति तद्भिन्नत्वम् इति योजयितुं शक्यते खलु। इदानीं रूपरहितत्वमात्रोक्तौ आकाशादौ अतिव्याप्तिः, तद्वारणार्थम् आकाशभिन्नत्वे सति, दिग्भिन्नत्वे सति, कालभिन्नत्वे सति, आत्मभिन्न इति कुतः न उच्यते? किं किं भवति? कश्चित् दोषो भवति इति। कः दोषः? लघौ उपाये सति यदि अतिव्याप्त्यादि वारणार्थं बहूनि दलानि योज्यन्ते तर्हि गौरवं भवति। अल्पः कश्चित् उपायः अस्ति चेत् अल्पेनैव उपायेन कार्यं साधनीयं खलु। कार्यं साधयितुम् उपायद्वयं वर्तते। सुलभः उपायः, गुरुभूतः उपायः। तर्हि कः उपायः आश्रयणीयः? लाघवं यत्र वर्तते तदेव खलु स्वीकर्तव्यम्। लाघवं यत्र वर्तते तदेव खलु स्वीकर्तव्यम्। अत्र अतिव्याप्तिर्भवति वा? तद्भिन्नत्वं योजयन्तु। अन्यत्र अतिव्याप्तिर्भवति वा? तद्भिन्नत्वम्। एवं सम्यक् वा? इदं सम्यक् नास्ति। अल्पेन उपायेन यदि अतिव्याप्त्यादिकं परिहर्तुं शक्यते तर्हि स एव उपायः आदर्तव्यः। सम्यक्। इदानीं तद्भिन्नत्वं योज्यते चेत् नैयायिकानां मते महान् क्लेशः अस्ति। इत्युक्ते तद्भिन्नत्वम् इति श्रुतं खलु, तत्र भेदः प्रविष्टः, भेदीयप्रतियोगिता प्रविष्टा, प्रतियोगितावच्छेदकं किमिति वक्तव्यम्। महान् क्लेशः अस्ति, बहु दीर्घं लक्षणं भविष्यति। अस्माकं श्रोतुं सुलभम्। अनुव्यवसाये अतिव्याप्तिः खलु, तर्हि अनुव्यवसायभिन्नत्वं योजयन्तु इति। किन्तु अनुव्यवसायभिन्नत्वं नाम किम्? अनुव्यवसायनिष्ठप्रतियोगितानिरूपित अनुयोगिताश्रय इदं सर्वमस्ति। तर्हि प्रतियोगितावच्छेदकं किमित्यपि चिन्तनीयम्। महान् तत्र प्रपञ्चः तस्मिन् लक्षणे आगच्छति। तद्भिन्नत्वनिवेशः इति किम् अन्यागतिर्नास्ति चेदेव। अवगतं वा? तद्भिन्नत्वम् इति दलम् अत्यन्तं गुरुभूतं वर्तते। तत्र बहवः पदार्थाः प्रविष्टाः सन्ति। अतः सः अन्ततो गत्वा आश्रयणीयः। तत्प्राक् किं चिन्तनीयं? लघुना उपायेन परिहर्तुं शक्यते वा दोषः इति चिन्तनीयं। सः लघुः उपायः कः इति वयम् अग्रिमकक्षायां चिन्तयामः। तावत्पर्यन्तं भवन्तः किं कुर्वन्ति? भवन्तः अपि चिन्तयन्तु, अहमपि चिन्तयामि, कश्चित् लघुभूतः उपायः लभ्यते वा? अवगतं न वा? इदानीम् अद्य घण्टां यावत् यदस्माभिः भाषितं भवद्भिः श्रुतं तत्र सारांशः 5 वाक्यैः वक्तुं शक्यते। प्रसङ्गागतं सर्वं स्मरन्तु। प्रसङ्गागताः विचाराः स्मर्तव्याः, केचन नियमाः उक्ताः ते स्मर्तव्याः, तत्सर्वं तिष्ठतु। किन्तु अद्य सारांशः कः? अनुमितेर्लक्षणं किम् इति पृष्टं चेत् अनुमितिः का इति उत्तरं न वक्तव्यम्। अनुमितेर्लक्षणम् असाधारणो धर्मः वक्तव्यः। सम्यक्। तत्किम् इत्युक्ते परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेर्लक्षणम्। अनन्तरं द्वयोर्दलयोः कृत्यम् उक्तं। कृत्यम् इति पदस्य अर्थः ज्ञायते वा? दलकृत्यम्। कृत्यम् इति पदं श्रुतं वा? अयमाचार्यः कृतकृत्यः इत्युक्ते तदेव कृत्यम् इत्युक्ते किम्? अयमाचार्यः कृतार्थः इत्युक्ते दलकृत्यम् इत्यत्र कृत्य इति पदस्य कः अर्थः इति प्रयोजनम् इत्यर्थः। दलस्य प्रयोजनं किमिति, किमर्थं तद्दलं स्थापितम्? अयमाचार्यः कृतकृत्यः इत्युक्ते प्रयोजनं साधितं तेन। कृतार्थः इत्युक्ते अर्थः प्रयोजनम् इत्यर्थः। अर्थपदस्य बहवः अर्थाः सन्ति खलु। कृतार्थः इति यदा पदं प्रयुज्यते तदानीम् अर्थपदस्य प्रयोजनम् इत्यर्थः। सार्थक्यं तदेव, तत्रापि अर्थपदस्य प्रयोजनमित्येव अर्थः। सार्थक्यं वर्तते इत्युक्ते प्रयोजनं वर्तते इत्यर्थः। सम्यक्। तर्हि दलकृत्यम् इत्युक्ते दलस्य प्रयोजनं चिन्तितं।
ज्ञानत्वमात्रोक्तौ प्रत्यक्षादौ अतिव्याप्तिः तद्वारणार्थं परामर्शजन्यत्वमिति तावन्मात्रोक्तौ ध्वंसे अतिव्याप्तिः तद्वारणार्थं ज्ञानत्वं तथा च लक्षणं परामर्शजन्यत्वे सति ज्ञानत्वम् एवमुच्यते चेदपि परामर्श अनुव्यवसाये अतिव्याप्तिस्तदवस्था एव तत्र दोषवारणार्थं किं क्रियताम् इति श्वस्तनकक्षायां चिन्तनं कुर्मः अस्तु वा समापयामः कोऽपि प्रश्नः अस्ति वा प्रश्नः अस्ति संशयः अस्ति चेत् निस्सङ्कोचं पृच्छन्तु अहं वृद्धो नास्मि भवादृशः एव साक्षात् प्रष्टुं शक्यते अयमाचार्यः अन्यथा चिन्तयति इति न चिन्तयन्तु अस्तु समापयामः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः